मेधां देवगणाः नमो नमः। पितरश्चोपासते दया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तं वन्दे गुरु परम्पराम्। अयिमान्यः व्यासश्री परिवारस्य महामान्याः सदस्याः भगवत्याः शारदाम्बिकायाः अपार करुणया विद्वत्तल्लजानां कृपाकटाक्षेण दीर्घ वर्षत्रयात् प्राक् प्रारब्धस्याः अस्याः यात्रायाः अविच्छिन्नतया गतिः अद्यापि दृश्यते। इयमेव यात्रा इयमेव गतिः भारतीय परंपरायाः संरक्षणार्थं संवर्धनार्थं परिपोषणार्थं च अस्माकं सर्वेषामेव व्रततुल्या सञ्जाता। यथा व्रतिनः यथा कथञ्चित् महता आनन्देनैव स्वकीयं व्रतं पालयन्ति तथैव वयमपि सर्वे व्यासश्री परिवारस्य सदस्याः भारतीय ज्ञाननिधेः पोषणार्थं प्रचारणार्थम् अपि च स्वकीय ज्ञान वर्धनार्थम् एव कार्यं कुर्मः। यथा कालम् आगत्य अस्याः यात्रायाः सफलतायै चेष्टां कुर्मः। अस्मिन् क्रमे अस्माभिः सह संयुक्ताः सन्ति आचार्याः शत्रुघ्न पाणिग्राही महोदयाः महान्तः वैदिकाः श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य छात्राः अध्यापकाश्च तत्रैव अध्ययनं कृत्वा कियत्कालं यावत् सोमनाथ संस्कृत विश्वविद्यालये अध्यापनावृत्तौ मग्नाः आसन्। इदानीं पुनश्च तत्रैव श्री जगन्नाथ संस्कृत विश्वविद्यालय वेद विभागस्य प्रमुख आचार्यत्वेन राराजन्ते। अद्य अस्माकम् अनुरोधं स्वीकृत्य ते समागताः सन्ति। एकस्य दुर्गविषयस्य चर्चा अद्य भविष्यति। यजुर्वेदे एकः महान् विषयः भवति अश्वमेधयागः। इदानीं प्रायशः अश्वमेधयागः कुत्रापि न आयोज्यते, यदि वा आयोज्यते प्रतीकात्मकतया एव आयोज्यते, किन्तु अस्य यागस्य आयोजने किं फलमस्ति तत्तु भिन्नम्, अपि तु तत्र वैदिक ऋषीणां का वैज्ञानिकता चिंता आसीत्। किं वा अस्य यागस्य आयोजने समाज विज्ञान दृष्ट्या अर्थ विज्ञान दृष्ट्या मनुष्य जीवन धारण दृष्ट्या च रहस्यं वर्तते। तस्य रहस्यस्य उद्घाटनार्थम् इमे युवानः यदि वा वयोवृद्धाः भवन्ति वैदिक शास्त्रे अतः तेषां उपहारविधात् वयं श्रोष्यामः। कालविलम्बं न करिष्यामि, प्रायशः विलम्बो जातः अद्य। इदानीम् अहम् अनुबन्धे प्रशांत कुमार मंगला महोदयाः एव कार्यक्रमम् अग्रे सारयिष्यन्ति। मन्ये दुर्गाशरणरथ महोदयाः नागताः सन्ति। अतः इदं मंगलवाक्यं विचिन्त्य प्रशांत कुमार मंगला महोदय सम्प्रार्थन्ति कार्यक्रमम् अग्रे सारयितुं। मंगला महोदय। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अयिमान्यः महर्षि
वेदव्यास राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः भारतीय ज्ञान परंपरा इति कार्यक्रमस्य सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः भारतमातुः योग्यपुत्रेषु अन्यतमाः बहूनां विश्वविद्यालयानां कुलपतिचराः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः आचार्याः हरिकृष्ण सत्पथि महोदयाः। भवन्तः सर्वे जानन्ति येषाम् आशीर्वादेन येषाम् अनुकम्पया अयं कार्यक्रमः प्रचलति ते भवन्ति अस्माकं गुरवः आचार्याः हरिकृष्ण सत्पथि महोदयाः। तेषां कार्यक्रमस्य प्रारम्भे अहं कृतज्ञतां विज्ञापयामि, साधुवादं ज्ञापयामि, अपि च अभिवन्दनं करोमि। तेषां चरणकमलयोः नतिततिः विज्ञापयामि। पुनश्च अस्य कार्यक्रमे ये प्रतिरविवासरं संयोजिताः सन्तः अत्र उपस्थितानां समेषां मङ्गला कवितामाध्यमेन स्वागतं कुर्वन्ति ते भवन्ति अपि अस्माकं समेषाम् आचार्याः गुरवः श्री जगन्नाथ संस्कृत विश्वविद्यालयात् लब्धवसराः साहित्यशास्त्रेषु कृतभरी परिश्रमः कविकोकिलाः आचार्याः प्रमोदचन्द्र मिश्र महोदयाः। तेषामपि अत्र अहं स्वागतं करोमि, तेषां चरणकमलयोः नतिततिः विनिवेदयामि। अस्य कार्यक्रमस्य ये भवन्ति समन्वयकाः ते आशुकवयः, प्रसिद्धाः आलङ्कारिकाः, साहित्यशास्त्रे कृतभरी परिश्रमाः छात्रवत्सलाः श्रीमन्तः बुद्धेश्वर षडङ्गी महोदयाः। छात्राणाम् उपकारार्थं ते दत्तप्राणाः भवन्ति। छात्राणाम् उपकारः कथं भविष्यति एतदर्थं ते सदैव यतमानाः सन्ति। छात्राणां संस्कृतं ये पठन्ति संस्कृत छात्राणां विज्ञान विषये कथं ज्ञानं भवेत् वा तत्र वेदे कथं विज्ञानं वर्तते एतत् सर्वं मनसि निधाय अद्य ते आमन्त्रणं कृतवन्तः। श्री जगन्नाथ संस्कृत विश्वविद्यालये कार्यरताः सन्ति शत्रुघ्न पाणिग्राही महोदयान् इति हेतोः ते अस्माकं समन्वयकाः आदौ धन्यवादार्हा इति हेतोः कार्यक्रमस्य प्रारम्भे तेषाम् अपि अहं स्वागतं करोमि, अभिवन्दनं करोमि। महदिदं सौभाग्यम् अद्य ये भवन्ति अस्माकम् आधारपुरुषाः तेषां विषये भवन्तः श्रुतवन्तः। युवानः विद्वांसः वेदविदः श्री जगन्नाथ संस्कृत विश्वविद्यालये वेद विभागे इमे भवन्ति वरिष्ठाः आचार्याः। इतः पूर्वं तत्र सोमनाथ संस्कृत विश्वविद्यालये ते वेद विभागे कार्यरताः आसन्। इदानीं ते विभिन्नेषु प्राशासनिक कार्येषु अपि ते संयोजिताः सन्ति। इति हेतोः तेषां कार्यक्रमस्य प्रारम्भे अहं व्यासश्री परिवार पक्षतः तेषां स्वागतं करोमि, साधुवादं विज्ञापयामि। तेषाम् अद्य आलोच्य विषयः वर्तते अश्वमेध यज्ञस्य वैज्ञानिकता। तत्र अश्वमेध यज्ञस्य सामाजिक वैज्ञानिकता एतत् अस्मिन् विषये ते अवश्यम् अत्र उपस्थापयिष्यन्ति। इति हेतोः कार्यक्रमस्य प्रारम्भे व्यासश्री परिवार पक्षतः तेषाम् अहं स्वागतं करोमि। अत्र भवन्तः जानन्ति अत्र उपस्थितानां समेषाम् अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः आनुष्ठानिकरूपेण स्वागतं कुर्वन्ति। इति हेतोः इदानीम् अहम् अनुरुन्धे आचार्यान् प्रमोदचन्द्र मिश्र महोदयान् कृपया अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं व्याहरन्तु इति। आचार्याः। चतुर्मुखमुखम्भोज वनहंस वधुर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती। परमवन्दनीयाः व्यासश्री परिवारस्य व्यासश्री नामकस्य अनुष्ठानस्य च अध्यक्षाः अस्माकं सर्वेषां मार्गदर्शकाः
कुलपतिचराः आचार्याः हरे कृष्ण शतपथि महाभागाः उपस्थिताः सर्वे ज्ञान पिपासवः विद्वांसः। इदं अनुष्ठानं व्यासश्री नामकं प्रति रविवासरं अत्यभिनवं कार्यक्रमं प्रस्तौति यत्फलतः नवीनान् विषयान् ज्ञातुं समग्रस्य देशस्य समग्र धरणीतलस्य च इति वक्तुं शक्यते। विद्वांसः अत्र संयुक्ताः भवन्ति। यथा कालं प्रारभते कार्यक्रमः अस्यानुष्ठानस्य, एतदर्थं सर्वेषां महान् आग्रहः परिलक्ष्यते। विशेषतः अस्यानुष्ठानस्य अध्यक्षपादाः आचार्याः हरे कृष्ण शतपथि महाभागाः विश्वविख्याताः वाग्मिनः अस्माकं सौभाग्यात् ते अस्माभिः सह सन्ति, अस्मान् यथा कालम् उपदिशन्ति। अतः कार्यक्रमस्य प्रारम्भे वयं तेषां स्वागतं सुस्वागतं व्याहरामः। येषां वचनामृतं पातुं प्रतिक्षणं विद्वद्धौरेयाः यतन्ते। प्रतिक्षणं यद्वचनामृतानां पानाय विज्ञाहृदि कामयन्ते। सुस्वागतं स्वागतमत्र तेषां सतां हरे कृष्ण बुधोत्तमानां। प्रतिक्षणं यद्वचनामृतानां पानाय विज्ञाः हृदि कामयन्ते। विज्ञाः कामयन्ते, परन्तु अस्माकं सौभाग्यात् अस्माकं कृते तत् सुलभं भवति। तेषाम् अध्यक्षवर्याणां वयं कार्यक्रमस्य प्रारम्भे सादरं सानन्दं सोत्साहं स्वागतं कुर्मः। प्रतिक्षणं यद्वचनामृतानां पानाय विज्ञाहृदि कामयन्ते। सुस्वागतं स्वागतमत्र तेषां सतां हरे कृष्ण बुधोत्तमानां। जानन्ति भवन्तः एवं भूते महनीये कार्यक्रमे अद्य यः विषयः निर्दिष्टोऽस्ति अश्वमेध यज्ञस्य वैज्ञानिकता। अस्य उपस्थापकाः सन्ति शत्रुघ्न पाणिग्राही महोदयाः। एवं भूतानां वेदविदां वयं स्वागतं कुर्मः। पाणिग्राहीति विदुषां शत्रुघ्नानां सुमेधसां सानन्दं स्वागतं कुर्वे वेद विद्या विवेचने। केवलम् एतत् न अपितु एवं भूतं कार्यक्रमं संयोजयितुम् एवं भूतं कार्यक्रमं यथाकालं विधातुं ये निरन्तरं प्रचेष्टन्ते ते भवन्ति बुद्धेश्वर षडङ्गीपादाः। श्री षडङ्गिनां वयं स्वागतं कुर्मः। तेषाम् आन्तरिक प्रचेष्टया कार्यक्रमोऽयं निर्विघ्नतया यथाकालं प्रसरति। व्यासश्री सर्वदा नवभाव संयुक्ता भवतु इति तेषां चेतसि काचित् निष्ठा वर्तते। व्यासश्री नवभावाढ्याः विभातु धरणीतले इति चिन्ता निमग्नानां स्वागतं श्री षडङ्गिनाम्। एवं भूतानां बुद्धेश्वर षडङ्गीपादानां वयं स्वागतं कुर्मः। संयोजकाः प्रशांत कुमार महोदयाः
तेषामपि सुस्वागतं व्याहरामः। संयोजकानां बुधशेखराणां नानाकलाकल्पनकोविदानां सुस्वागतं स्वागतमत्र कुर्वे प्रशान्तनाम्ना लसतां बुधानां। पुनश्च वयं पश्यामः समग्र देशस्य विद्वद्धौरेयाः अत्र संलग्नाः सन्ति। अतः सर्वेषां स्वागतं व्याहरामः। उपस्थितानां विबुधोत्तमानां नानाकलाकल्पनकोविदानां सुस्वागतं स्वागतमत्र कुर्वे सभास्थले पंडितराजपूर्णे अस्मिन् सभास्थले सर्वेषां विदुषां स्वागतं सुस्वागतं। जयतु भारतं, जयतु संस्कृतम्। वयं कृतकृत्याः आचार्याः भवताम् आशीर्वादः अस्माकं समेषाम् उपरि तिष्ठतु इति अस्माकम् आशा। पुनः एकवारं व्यासश्री परिवार पक्षतः भवतां चरणकमलयोः नतिततिः विनिवेदयामि। इदानीं मन्ये अस्माकं सभापतयः उपस्थिताः सन्ति। अस्तु, इदानीं भवन्तः जानन्ति कार्यक्रमस्य प्रारम्भे अस्माकं सभापतयः अस्माकं कृते आशीर्वचनं प्रयच्छन्ति, अपि च अस्य कार्यक्रमस्य उद्देश्यं प्रतिपादयन्ति। तर्हि इदानीम् अहम् अनुरुन्धे अस्माकं सभापति महोदयान् कृपया अस्माकं समेषां कृते आशीर्वादवचन पुरस्सरम् अस्य कार्यक्रमस्य उद्देश्यं रहस्यम् उपस्थापयन्तु इति। आचार्यः। धन्यवादाः महला महोदयाः, अत्र उपस्थितेभ्यः सर्वेभ्यः विद्वद्वरेभ्यः अस्माकं व्यासश्री परिवारस्य सदस्येभ्यः नमो नमः। अद्य अस्माकं यत् आलोचनाचक्रम् अनुष्ठीयते तत्र ये विशिष्ट आधारपुरुषरूपेण अत्र योगदानं कुर्वन्ति ते भवन्ति वेदविद्यायाः महान्तः विशारदाः पंडिताः प्रोफेसर शत्रुघ्न पाणिग्राही महोदयाः। इतः पूर्वं सोमनाथ संस्कृत विश्वविद्यालये वेदम् अध्यापयन्तः आसन्। सम्प्रति जगन्नाथ संस्कृत विश्वविद्यालये वेदम् अध्यापयन्ति। अतीव कृतविद्याः विद्वांसः ते अद्य जं विषयम् आधारीकृत्य स्वकीयं सम्भाषणम् उपस्थापयन्ति। सः विषयः अतीव गुरुत्वपूर्णः। इतः पूर्वमपि वेदशास्त्रस्य एकस्मिन् प्रसङ्गे कथं वैज्ञानिकतत्त्वं निहितम् अस्ति तद्विषये अपि आलोचनाचक्रं विगत सप्ताहे अस्माभिः आयोजितम्। अद्य तु अश्वमेधयागस्य वैज्ञानिकं महत्त्वं किमस्ति तद्विषये पाणिग्राही महोदयाः स्वकीयं भाषणम् उपस्थापयिष्यन्ति। अस्मिन् कार्यक्रमे मया दृश्यन्ते बहवः एव जनाः, पंडिताः, अनुसन्धातारः, विद्यार्थिनः तथा अस्माकं परिवारस्य सदस्याः उपस्थिताः सन्ति। तेषां पुनरेकवारं सर्वेषामहं स्वागतं सुस्वागतम् अभिनन्दनं शुभाभिनन्दनं च तेभ्यः विनिवेदयामि। तेषां सहयोगेन अयं कार्यक्रमः एतादृशः कार्यक्रमः सफलः सञ्जायते। भवन्तः सर्वे जानन्ति अस्माकं कार्यक्रमः सम्प्रति गिनीस् बुक् आफ् रेकर्ड् अपि लिपिबद्धः सञ्जातः। कुतः बहूनि वर्षाणि यावत् ऑनलाइन द्वारा तत्र कंटिन्यूअसली धारावाहिकरूपेण एव अस्माकं कार्यक्रमः प्रचलति। कदाचित् अपरः कार्यक्रमः
तत्र प्रतिरुद्धः भवति किन्तु प्रतिषिद्धः भवति किन्तु एतादृशः कार्यक्रमः अनायासेन बिना विघ्नेन एव प्रचलन् अस्ति। एतदर्थं जे एतादृशस्य कार्यक्रमस्य संयोजकाः भवन्ति, कर्तारः भवन्ति अस्माकं बुद्धेश्वर षडङ्गी महोदयाः, प्रशांत महला महोदयाः, उमाकांत पंडा महोदयाः, अस्माकं प्रोफेसर प्रमोद चंद्र मिश्र महोदयाः, तेभ्यः सर्वेभ्यः अहं कृतज्ञतां विनिवेदयामि। सुहृदः, एतदेव अनस्वीकार्यं यत् जतः प्रभृति मानव सभ्यतायाः अयमारम्भः सञ्जातः ततः प्रभृति एव विज्ञानस्य अस्तित्वम् आसीत्। जतः विज्ञानं मनुष्यस्य जीवनेन सार्धम् ओतप्रोतरूपेण एव संयुक्तम् अस्ति। विज्ञानं विहाय मनुष्यस्य जीवनं कदाचिदपि जीवितुं न शक्नोति। अतः आदौ एव यदा सृष्टेः प्रारम्भः अभवत् वा सृष्टि प्रक्रियायां, यद्यपि सृष्टि प्रक्रिया प्रसंगे बहवः मतवादाः सन्ति। पुराणेषु एकः मतवादः डार्विन मतवादः विद्यते, थ्योरी ऑफ इवोल्यूशन इति विद्यते। अन्येषु शास्त्रेषु अन्यविधाः मतवादाः सन्ति। परन्तु एतत् यत् सर्जनं सञ्जातं तत्र यत् कौशलं ब्रह्मणावलम्बितं भवतु, प्रकृत्यावलम्बितं भवतु, मानवैः अवलम्बितं भवतु, जेन केनापि तत् कौशलम् अवलम्बितम् अस्ति, तत्र विज्ञानमेव आसीत्। अतः मनुष्यस्य तत्र मानव जातेः उषः कालात् एव वस्तुद्वयम् अस्माकं जीवनं नियन्त्रयति। उपादानद्वयम्, एकं विज्ञानम् अपरं ज्ञानम्। यदि ज्ञानं स्यात् तर्हि विज्ञानं विना जीवनं निष्फलम्। यदि विज्ञानं स्यात् तर्हि ज्ञानं विना अपि जीवनं निष्फलं भविष्यति। ज्ञानं विज्ञानम् एकस्याः मुद्रायाः पार्श्वद्वयम्। ज्ञानं यदि मुख्यं पुष्पं भवति, if it becomes the flower, then science is its fragrance, sugandhi. विज्ञानं भवति तस्य पुष्पस्य एव सुगन्धि। अतः यदा वेदेषु विज्ञानम् इति विषये वयम् आलोचनं कुर्मः तदा एतदेव मनसि अवधारणीयम् यत् वेदे ज्ञानेन सार्धं विज्ञानम् उभयमेव सन्निहितम् अस्ति। द्वे विद्ये वेदितव्ये परा अपरा च। एकं तत्त्वज्ञानम् अपरं तु विज्ञानम् एव भवति। विज्ञानद्वारा वयम् उपयुक्त जीविका निर्वाहं कुर्मः और ज्ञानद्वारा अस्माकं जीवनं पवित्रं भवति, धन्यं भवति, अस्माकं आध्यात्मिकं ज्ञानमपि तत्र सुदृढं भवति, तत्र पराविद्या द्वारा। अतः केवलं परितापस्य विषयः भवति यत् सम्प्रति एतादृशः समयः समायातः यत् वयम् अथवा अन्य वैज्ञानिकाः ते प्रचेष्टां कुर्वन्ति यत् वेदे किं विज्ञानम् अस्ति इति तत् उद्भावयितुम् इति परितापस्य विषयः। यथा ज्ञानमयः वेदः तथा विज्ञानमयः अपि वेदः, यथा ज्ञानमय कोशः तथा विज्ञानमय कोशः अपि। अतः भवन्तः पश्यन्तु, अश्वमेध यज्ञः, यः कोऽपि यज्ञः भवतु, कदा पर्जन्यः भवति, कदा वर्षाकालः आगच्छति, कदा वृष्टिर्भवति, तत्र वाटर साइकल द्वारा इति वैज्ञानिकाः कथयन्ति। तत्तु स्पष्टरूपेण यज्ञमाध्यमेन अस्माकं महत्तमैः वैज्ञानिकैः ऋषिभिः एव प्रतिपादितम्। होमानन्तरं यज्ञानन्तरं तत्र वायुमण्डलम् एतादृशं भवति येन तत्र
जलानां बाष्पीभवनं, तदनन्तरं घनीभवनं, तदनन्तरं वर्षणम् एवं एतदर्थं प्रायशः भवन्तः पश्यन्तु यत्र कुत्रापि यज्ञ कार्यं भवति तदनन्तरं वृष्टिः अवश्यं भविष्यति। कारणं किं? पुनः तु वृष्टेः संसाधनार्थम् अपरः एकविधः यज्ञः अस्ति, किन्तु सामान्य यज्ञस्य सम्पादनार्थम् अपि दिनत्रयानन्तरं वा दिनचतुष्टयानन्तरं वा दिनद्वयानन्तरं पूर्णाहुतेः अनन्तरमेव, कदा पूर्णाहुतेः प्रागेव वृष्टिः अवश्यं भविष्यति। एतत् विज्ञानं कथं भवति? वृष्टिः यज्ञेन सार्धं वृष्टेः सम्पर्कः यत् किमपि भवतु, सः यज्ञ कार्यक्रमः अस्तु अथवा अस्माकं होम कार्यक्रमः अस्तु अथवा अंतरिक्ष विज्ञानम् अस्तु अथवा पदार्थ विज्ञानम् अस्तु रसायन विज्ञानम् अस्तु चिकित्सा विज्ञानम् अस्तु तत् सर्वमेव पूरा काले भारतवर्षे पृथिव्यामेव वेदशास्त्र माध्यमेन सन्निहितम् आसीत्, उपस्थितम् आसीत्। नो चेत् मानव जीवनं तु जीवितुम् असह्यम् आसीत्। मानव जीवनस्य कृते प्रातः उत्थाय यद्यद् वस्तु अपेक्षते, अपि तु एतत् अस्माभिः कथयितुं शक्यते यत् अत्र सम्प्रति उत्थानानन्तरम् अस्माभिः तत्र ब्रश द्वारा एवं कलगेट द्वारा दन्तमर्जनं क्रियते, किन्तु तस्मिन् समये तत् नासीत्। अस्य नायमर्थः यत् किन्तु दन्तमर्जन कर्मणि तत्तु कलगेट इति परिवर्ते अन्यत् किमपि वस्तु उपयोजितम् आसीत्। तत्र अत्र तु सम्प्रति तु अस्माभिः बहवः एव बहूनि उपादानानि किन्तु भारतवर्षस्य एतत् दुर्भाग्यम्। उपादानानां प्राथमिकं स्वरूपं तदपि विज्ञानेन सम्भवम् आसीत्। जैः ऋषिभिः एव तत्र आविष्कृतम्। तेषां ऋषीणां नाम वयं न जानीमः। ऐन्स्टाइन इत्यस्य नाम बहु प्रचारः भवति, न्यूटन इत्यस्य नाम बहु प्रचारः भवति, व्यासस्य नाम तु प्रचारः न भवति, वाल्मीकेः नाम प्रचारः न भवति, भरद्वाजस्य नाम प्रचारितं न भवति। अतः अस्माभिः कथ्यते यत् नहि भारतवर्षे विज्ञानं नासीत्, वयं विज्ञानं शिक्षयामः। भवतु सम्प्रति शत्रुघ्न पाणिग्राही महोदयाः विज्ञानस्य तत्त्वं कथं सन्निहितम् आसीत्, ऋषयः कथं वैज्ञानिकाः आसन्, न केवलं दार्शनिकाः, न केवलं काव्यकाराः, न केवलं मन्त्रद्रष्टारः, अपि तु वैज्ञानिकाः आसन्। तद् विषये ते सविशदं कथयिष्यन्ति। विशेषतः वैज्ञानिकाः शृण्वन्तु, ते यथा कथयन्ति अस्माभिः एतेन आविष्कृतं पदार्थ विज्ञानस्य अध्यापन समये, तत्र चिकित्सा विज्ञानस्य ये अध्यापन समये अथवा रसायन विज्ञानस्य अध्यापन समये वयं वाग्भट्टस्य नाम विस्मरामः, वयं तत्र नागार्जुनस्य नाम विस्मरामः, वयं ऋषीणां नाम विस्मरामः, जे अंतरिक्ष विज्ञान विशारदाः आसन्। किन्तु परवर्तिनि काले किं सञ्जातं, संस्कृत शास्त्रं कुत्रापि गतं, सम्प्रति नवीन शास्त्राणि कलिजुग शास्त्राणि आगतानि। अब कलिजुग शास्त्रस्य मुख्यं लक्ष्यं भवति जः आविष्कर्ता जः रचयिता तस्य नाम सर्वैः प्रथमतः अध्येतव्यं, नो चेत् मार्क् नागमिष्यति। भवतु एतत् तु अस्माकं दुर्भाग्यं। वयं कथयामः इतिहासस्य जनकः
कश्चन पाश्चात्य विद्वान हेरोडटस व्यासं वयं विस्मरामः वाल्मीकिं वयं विस्मरामः जेतु स्वकीयया धीषणया समग्र भारतवर्षस्य कथं पृथिव्याः अपि इतिहासं विरचितवन्तः। और सम्प्रति इतिहासकाराः कथयन्ति नहीं तत्तु केवलं पुराणं, तत्र केवलं वाग्विलास संभूतं किमपि कपोल कल्पितं कथावस्तु भवति। कथावस्तु कपोल कल्पितं कुतः अस्माभिः न दृष्टं तत्। अरे जत् किमपि जत् अस्माभिः दृश्यते तदेव अस्ति, जत् न दृश्यते तदेव किं नास्ति। एतत् भवतां शिलालेख विषये प्रमाणं यावत् पर्यन्तं न लभ्यते तावत् पर्यन्तं तत् इतिहासस्य अंश विशेष भवितुं नार्हति इति। किमर्थं शिलालेखे किं भ्रमाः न सन्ति। अशोक द ग्रेट कलिंग विजयानन्तरम् आगत्य अत्र शिलालेखानामेव रचनां कारितवन्तः। ते कारितवन्तः। अब ते यदा स्वयं अशोकः स्वयं यदा शिलालेखान् कारयति, शिलालेखानां रचनाम् अन्यैः कारयति, तस्मिन् समये शिलालेखे यत् उपादानं स्थास्यति तत् अशोकस्य प्रसंगे तत् सर्वं सत्यम्। अरे अशोकः तु धनं दत्त्वा कथयिष्यति अत्र लिख जत् अशोकस्य आगमनानन्तरं कलिंगस्य लक्षाधिकाः जनाः छागवत् मृतवन्तः। तथैव ते लिखितवन्तः। कदा दयानद्या लिख तत्र लिख दयानद्याः जलं रुधिराक्तं जातं रुधिरं जातम्। एवं प्रकारेण सर्वं तु शिलालेखादिकं तु विश्वासयोग्यम् इति कथयितुं न शक्यते। सर्वमपि पुराणं सत्यम् इति अस्माभिः कथयितुं न शक्यते। किन्तु वर्णना प्रभावात् कुत्र कुत्र आधिक्यं विद्यते, कुत्र कुत्र न्यूनता विद्यते। किन्तु विज्ञानम् अवश्यमासीत्, सम्प्रत्यपि अस्ति। विज्ञानं स्थास्यति। विज्ञानेन विना मनुष्यस्य जीवनं दुर्विषहं भवति। अतः केवलं विज्ञानस्य आविर्भावः पाश्चात्य वैज्ञानिकैः कारितः इति कथनं हास्यास्पदं भवति। अतः आगच्छन्तु वयं सर्वे शृणुमः। प्रोफेसर शत्रुघ्न पाणिग्राही महोदयाः जेतु अस्माकं प्राच्य विद्या विशारदाः वेद विद्वांसः भवन्ति, अपि च बहु यज्ञ कार्यं सम्पाद्य तेषां महती अनुभूतिरस्ति जे कथं विज्ञानेन सार्थम् अश्वमेध यज्ञस्य भवतु वा अन्यविधस्य यज्ञस्य भवतु सम्पर्कः विद्यते। भवतु आगच्छन्तु सर्वे श्रोष्यामः, सावधानतया एव श्रोष्यामः। श्रवणेन अस्माकं ये विद्यन्ते अनुसन्धातारः विद्यार्थिनः तेषां सर्वेषां महती शैक्षिकी प्रगतिः अवश्यं भविष्यति इति अहं कथयामि। पुनरेकवारं सर्वेभ्यः कृतज्ञता प्रदान पुरस्सरं विरमामि विस्तरात्। धन्यवादाः, नमस्कारः। वयं कृतकृत्याः आचार्याः भवन्तः परा अपरा इति द्वे विद्ये भवतः अस्मिन् विषये अत्र उपस्थापितवन्तः। पुनश्च किं नाम विज्ञानं, विज्ञानं ज्ञानं, विज्ञान ज्ञानयोर्मध्ये किं सादृश्यं किं वैसादृश्यम् अस्मिन् विषये, पुनश्च अस्माकं जीवने विज्ञानं कथम् अंगांगी रूपेण जडितं वर्तते अस्मिन् विषये भवन्तः सम्यक् अत्र उपस्थापितवन्तः। इति हेतोः व्यासश्री परिवार पक्षतः भवतां कृते पुनः एकवारं साधुवादं कृतज्ञतां विनिवेदयामि। तर्हि इदानीं वयं प्रकृतम् अनुसमयः जातः। तर्हि आगच्छन्तु अस्माकं ये भवन्ति आधारपुरुषाः तेषां विषयः वर्तते अश्वमेध यज्ञे वैज्ञानिकता। तर्हि इदानीम् अहम् अनुरुन्धे अस्माकम् आधारपुरुषान् आचार्यान् शत्रुघ्न पाणिग्राही महोदयान् ये वस्तुतः वेदविदः भवन्ति ते अद्य विषयम् उपस्थापयिष्यन्ति। आचार्याः भवन्तः भवतां विषयम् उपस्थापयन्तु इति।
श्री गुरुभ्यो नमः हरिः ओम् प्रणो यत्सत्वर्यमा प्रपूषा प्रसरस्वती प्रवाग्देवी ददातु नः हर्यमणं बृहस्पतिमिन्द्रं दानाय चोदय वाचं विष्णुगुं सरस्वतीगुं सवितारं च वाचनम् पावकान सरस्वती वाजे गर्भाजिनीवती यज्ञं वस्तु धिया वसुः हरिः ओम्। परम सम्माननीय महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य अध्यक्षाः एवं च अस्य कार्यक्रमस्य सभापतयः अस्माकं गुरुचरणाः प्रातस्मरणीयाः आचार्याः प्रोफेसर हरेकृष्ण खत्पति महोदयाः एवं च अस्मिन् उपक्रमे समुपस्थिताः अन्ये मम गुरवः आचार्याः प्रमोदचन्द्र मिश्र महोदयाः एवं च अस्य एव कार्यक्रमस्य ये समन्वयकाः सन्ति ज्येष्ठ भ्रातरः डॉक्टर बुद्धेश्वर षडङ्गी महोदयाः अस्य कार्यक्रमस्य संयोजकाः आचार्याः प्रशांत कुमार महोदयाः एवं च अस्मिन् उपक्रमे समुपस्थिताः सर्वे विद्वांसः विदुष्यः छात्राः छात्राश्च सर्वेभ्यो नमो नमः। अद्य मत्कृते सुखस्य दिवसः। किमर्थम् इत्युक्ते महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र द्वारा अयं कार्यक्रमः बहुकालात् मया दृष्टं, बहुकालात् अद्यावधि पर्यन्तं निरवच्छिन्न भावेन एव प्रचलति, येन छात्राणाम् अस्माकं अध्यापकानामपि सर्वेषां विदुषाणां सर्वेषाम् अपि ज्ञानवर्धनं भवति। अतः एते ये सन्ति समन्वयकाः ते प्रशंसराः। अद्य आलोचनाः विषयो वर्तते अश्वमेध जागे वैज्ञानिक रहस्यं। भवन्तः सर्वे जानन्ति अस्माकं वेदः भवति एव यज्ञप्रधानः। यज्ञं सम्पादयितुम् एव वेदानाम् आविर्भावः। अतः यज्ञः इत्युक्ते साक्षात् प्रजापतिः। एषो वै प्रत्यक्षं यज्ञः तत् प्रजापतिः। प्रजापतिरेव यज्ञस्वरूपः। स एव यज्ञः अस्माकं धर्मः। जागादिरेव धर्मः इति स्मृतिवचनात् स्पष्टं भवति। तर्हि यागशब्दस्य अर्थः, तर्हि यागः कतिविधः इति तेषां स्वरूपं किम् इति प्रश्नः अपि आगच्छन्ति मनसि। तत्र वेदे यज्ञशब्दस्य यदि वयं चर्चां कुर्मश्चेत् तर्हि तत्र देवपूजा संगतिकरण दानेषु एव तत्र प्रयुक्तं भवति। देवपूजा इत्युक्ते देव इत्युक्ते कः? देवो दानाद्वा द्वीपानाद्वा द्योतनाद्वा द्युस्थाने वा भवति इति आचार्य यास्कः स्वकीय अनिरुक्तग्रन्थे प्रतिपादयति। सः देवः यः अपरेभ्यः किमपि ददाति तस्य पूजा इत्युक्ते तस्य सत्कारः, यथा योग्यं व्यवहार इत्युक्ते देवपूजा। तत्र देवपूजा कर्तुं तत्र द्रव्यो भवत्येव मुख्य अस्माकं द्रव्यं भवति, तस्य त्यागं भवति। तेन द्रव्येण एव तस्य देवस्य सत्कारो भवति। अनन्तरं भवत्येव संगतिकरणं। संगति नाम किं नाम संगतिकरणम् इत्युक्ते प्राकृतानां पदार्थानां यथोचितमात्रासु तथा संयोगकरणमेव भवति संगतिकरणम्। येन प्राणिनां कल्याणम् उत्कर्षो वा स्यात्। श्रेष्ठानां धर्मात्मानां विदुषां संगश्च भवत्येव संगतिकरणम् अपि च। दानम् इत्युक्ते स्वयं उपार्जितस्य धन सम्पत्ति विद्यादीनां प्राणिमात्रस्य वा कल्याणाय एव उत्सर्जनं नाम दानम्। परन्तु आचार्य कात्यायनेन उक्तं तत्र यज्ञ इति शब्दस्य को अर्थः इत्युक्ते सः कथयति देवतोद्देश्येन द्रव्यत्यागो नाम यागः। अर्थात देवान् उद्देश्य
अग्नौ द्रव्यस्य संयोगः भवति चेत् तर्हि यागः भवति। तर्हि यागो नाम एकेन सह अपरस्य मेलनम्, एकेन सह अपरस्य मेलनं भवति यागः। यागेपि द्रव्यस्य तथा देवतायाः संयोगः भवति। अतः जाग इत्युक्ते जाग जोगयोर तत्र जाग इत्युक्ते द्रव्य देवतयोर्मध्ये मेलनम्। जाग जोगयोर भेदः नास्ति। जोगस्य सिद्धिः जागेनैव सम्भाव्यते। अस्य संसारस्य सृष्टिः यज्ञादेव भवति। दशपूर्णमासाभ्याम् अस्य जगतः सृष्टिः। अग्निहोत्रेण अस्य विश्वस्य पालनं भवति। सोमेन देवाः जायन्ते, सौत्रामण्यं मानवाः जायन्ते। कथम् इत्युक्ते तत्र हि सौत्रामण्यं सुरां पिबेते, सुरां तत्र भवति मलिनतत्त्वं, यत्र तत्र मलिनतत्त्वं तत्र तत्र मानवत्वं, यत्र शुद्धत्वं तत्र देवत्वं। सोमे शुद्धतत्त्वं वर्तते, अतः सोमेन देवाः जायन्ते। अत्र किं भवति, यागकर्मणि मुख्यरूपेण अग्निना सह द्रव्याणां संयोगो भवति। यदा अग्निना सह द्रव्याणां संयोगो भवति तदा एव सृष्टिरचना कार्यम् इति उच्यते। एतदर्थम् अग्निसोमात्मकं जगत् इति कथ्यते। अत्र ब्रह्माण्डस्य पिण्डस्य च स्थूलरचना कार्यं, स्थूल सूक्ष्मरचनां च क्रमशः परिज्ञापयितुमेव अग्निहोत्र, दश पूर्णमास, चातुर्मास्यादि, अश्वमेधादि श्रौतयागाः प्रकल्पिताः सन्ति। विविधानां श्रौतयज्ञानां प्रकल्पना सृष्टि विज्ञापयितुमेव कृता वर्तते। अत्रापि आलोचनायाः विषयः यत् वर्तते, यदस्ति आलोचनायाः विषयः अश्वमेधयाग प्रसङ्गः, तदपि सृष्टि विज्ञापयितुमेव कृता वर्तते। कथम् इत्युक्ते अत्र अश्वमेधयागे विशेषरूपेण अश्व इति शब्दस्य यदि अर्थं वयं पश्यामश्चेत् अश्वः भवति एव सूर्यः, सः भवति ऋणात्मकं वा धनात्मकं वर्तते, सः भवति एव धनात्मकम्। अपरश्च वर्तते एव तत्र इयं प्रकृति, या प्रकृति वर्तते सा प्रकृति सोमात्मिका। अतः ऋणात्मकम् इयं प्रकृति सूर्येण साकम् आगत्य तत्र सृष्टिरचनां कार्यं करोति। एतदर्थं तत्र अश्वमेधयागस्य मुख्यं कार्यं भवति एव सृष्टिरचना कार्यम्। तत्र इदानीं वयम् अश्वमेधयागस्य स्वरूपं वा किम् अस्ति, अश्वमेधयागस्य तत्र विषयवस्तु तत्र आदौ चर्चयामः, अनन्तरमेव पश्यामः किम् अस्ति अश्वमेधयागस्य वैज्ञानिकत्वम्। अश्वमेधयागः मुख्यरूपेण शुक्लयजुर्वेदे काणसंहितायां, शुक्लयजुर्वेदस्य माध्यन्दिनसंहितायाम् उभयत्रापि तत्र अस्य यागस्य वर्णनं दृश्यते। शुक्लयजुर्वेदस्य 22तम अध्यायतः 25 अध्यायं यावत् अश्वमेधयागस्य वर्णनं दृश्यते। शुक्लयजुर्वेदस्य काणसंहितायां तत्र 24 अध्यायतः आरभ्य 29 अध्यायं यावत् अश्वमेध, तत्रापि क्षीण अध्यायाः सन्ति, क्षीणमन्त्राः अपि दृश्यन्ते, अश्वमेधयागस्य वर्णनं दृश्यते। तत्र मुख्यरूपेण अयं यागः भवति एव श्रौतयागः। अश्वमेधयागः भवति श्रौतयागः। अस्मिन् यागे अश्वः भवति द्रव्य, अश्वः द्रव्यरूपेण अश्वः स्वीक्रियते। ऐतरेय ब्राह्मणे एवं च शतपथ ब्राह्मणे च श्रूयते पुरुष, अश्व, गो, अवि, अजाख्यानं पंचविधानां पशूनां एव निर्देशो वर्तते। तेषाम् आलम्बनं वक्रिया भवति, तेषाम् आलम्बनं वक्रियते। तत्रैव पंचपशवो मेध्या इति उक्ताः। तत्र किमर्थम् इत्युक्ते मेध्या इत्युक्ते पवित्राः। तत्र एते पंचपशवः ये सन्ति ते पवित्राः, मेध्याः। मेध्य शब्दस्य अपरेपि बहवः अर्थाः सन्ति। मेध्य शब्दस्य सार अर्थात् मेध्य शब्दस्य अर्थः भवति अन्नमपि। तत्र एते भवन्ति मेध्याः, एते पंचपशवः। अत्र अश्वमेध इति नामकरणम् एतदर्थं जातम्।
अत्र अस्य यागस्य फलं किम् अस्ति इत्युक्ते ब्रह्महत्या दोषदूरीकरणार्थम् अयं यागः परिपाल्यते। भगवता रामचन्द्रेणापि अयं यागः सम्पादितः। अस्य कर्मणो अधिकारी वर्तते अभिषिक्तः सार्वभौम राजा। फाल्गुन मासे शुक्लपक्षे अष्टम्यां नवम्यां वा तिथौ अस्य आरम्भः क्रियते। अश्वमेधाय यस्य अश्वस्य वर्णनं क्रियते तस्य पूर्वार्धो भागः कृष्णवर्णो भवति, पश्चातन भागः श्वेतवर्णः, ललाटे च शकटाकारं श्वेतचिह्नम् अपि अपेक्षितं वर्तते। अस्मिन् प्रसंगेपि तत्र श्रूयते शतपथ ब्राह्मणे। अत्र अश्वमेधी अश्व ईशान्यं दिशि उत्सृज्यते तम धारिणः अश्वरक्षिणो अनुयान्ति। ते एक संवत्सरं पर्यन्तम् अश्वं भ्रामयित्वा प्रत्यानयन्ति। एक वर्षं जागत अयं यागः प्रचलति। अत्र मुख्य रूपेण अश्वमेधीयास्य अस्य अश्वस्य कृष्णं वा शरीरं किं भवति रज्जुभिः परिवेष्टयन्ति। रज्जूनां पर्यन्त भौगिक तत्र रज्जूनाम् आबद्ध अनन्तरं सप्तविंशत्युत्तरं शतत्रयम् अस्य अश्वस्य आगमनानन्तरं सप्तविंशत्युत्तरं शतत्रयं ग्राम्याः पशवः, षड्युत्तर द्विशतम् आरण्याः पशवः, एकादशी न पशवः आहत्य नवोत्तराणि षट्शतानि 609 पशवो भवन्ति जेषां तत्र ग्रहणं भवति अस्मिन् यागे। परन्तु यागस्य अन्ते जे अरण्याः पशवः भवन्ति अरण्यानां पशूनाम् उत्सर्जनं भवति। जे शिष्टाः ग्राम्याः पशवः भवन्ति तेषाम् आलम्बनं भवति। अनेन प्रकारेण अश्वमेध यागस्य तत्र प्रतिपाद्यो विषयो वर्तते। अत्र अयं यागः एक वर्षं यावत् चलति। अस्मिन् समये तत्र जे ऋत्विजाः भवन्ति ते परस्परं वार्तालापं कुर्वन्ति। स एव प्रसङ्गो भवति ब्रह्मोद्य प्रसङ्गः। अत्र ब्रह्मोद्य प्रसङ्गे तत्र बहुविधाः प्रश्नाः आगच्छन्ति। तेषां प्रश्नानाम् उत्तराणि अपि अत्र मिलति। मन्त्रभागे एव तत्र दृश्यते। मन्त्रे एव तत्र प्रश्नः अपि मन्त्रे एव वर्तते। मन्त्रभागे मन्त्रेण एव तत्र तेषां मन्त्राणाम् उत्तरभागोऽपि वर्तते। अनेन प्रकारेण तत्र चर्चा भवति। सम्प्रति इदानीम् अश्वमेध विषये सम्बन्धे चर्चयामः। अश्वमेधस्य कर्मणो जे प्रमुखांशाः भवन्ति तेषु प्रमुखांशो भवति किम् अस्ति इतः पूर्वं मया उक्तं तत्र यज्ञं कर्ममेव तत्र सृष्टि विज्ञापयितुमेव अश्वमेध यागः क्रियते अस्माभिः। अश्वमेधिकं कर्म आधिदैविकस्य जगतः कस्यचित् यज्ञस्य प्रतिरूपकं वर्तते। कथम् इत्युक्ते अस्यैव यागस्य कर्ता कः? कर्ता भवति एव सार्वभौम राजा। स एव भवति अस्य यागस्य कर्ता। लौकिक अश्वमेध यागे यजमान रूपः सार्वभौम राजा भवति। अत्र अस्य यागस्य कर्ता। अश्वस्य राज्ञ तेजसः प्रतीकत्वात् उभौ परस्परौ सम्बद्धौ स्तः। तत्र कथम् इत्युक्ते आधिदैविक अश्वमेधे सूर्य एव सार्वभौम राजा। इतः पूर्वं मयापि उक्तं तत्र सूर्यः एव भवति सार्वभौम राजा। स एव अश्वमेध यज्ञं करोति। परन्तु स एव अश्वः अर्थात सूर्य एव स्वयं राजा स्वयमेव पशुः। कथम् इदानीं प्रश्नः आगच्छति कथम् एव तत्र सूर्य एव स्वयमेव अश्वः स्वयमेव। तत्र तस्मिन् प्रसंगे अस्माकं शुक्लयजुर्वेदस्य काणसंहितायाम् एकः मन्त्रः दृश्यते। ऊनविंशतितमः मन्त्रः सूर्यः पशु आसीत्। सूर्यः पशु आसीत्, वायुः पशु आसीत्, अग्निः पशु आसीत्। अर्थात अयम् अश्वः स एव अश्वः सूर्योऽपि वर्तते, अग्निः अपि अस्ति, वायुः अपि अस्ति। तस्य अस्यस्यापि
संस्कारं भवति स एव तस्यैव अश्वस्य संस्कारं कः करोति तस्य अश्वस्य संस्कारं स्वयं सूर्यदेवः करोति तस्य अस्य संस्कारम् एव अग्निदेवोऽपि करोति एवं वायुदेवोऽपि करोति अर्थात् अत्र प्रश्नः आगच्छति स्वयमेव सूर्यः कथं स्वस्य संस्कारं करोति अस्मिन् प्रसंगे एकः मन्त्रः दृश्यते स्वयं वाजिन् स्तन्वं वंकल्पयस्व स्वयं यजस्व स्वयं जुषस्व महिमाते अन्यसा न सन्न्यसे स्वयं एव वाजिन् इत्युक्ते वाज शब्दस्य अर्थः भवति अन्नम् अन्नवत् अन्नवत् अश्व तन्वं नाम शरीरं शरीररूपम् अन्नरूप शरीरयुक्तम् अश्वम् अश्वस्य शरीरम् एव भवति वाजं वाज इत्युक्ते शब्दस्य अर्थः भवति अश्वोऽपि वाज शब्दस्य अर्थः भवति अन्नम् अत्र कथयति स्वयं एव यजस्व कथं देवान् स्वयं एव यजस्व स्वयं अश्वः स्वयं यजति कथम् इत्युक्ते स्वशरीरं स्वम् उद्दिश्य एव त्यागं करोति अतः अश्वमेध याग प्रसंगे अयं प्रसंगः आगच्छति संज्ञपनात् अश्वः प्रत्यक्षं म्रियते तर्हि कथम् अमरता प्रतिपादनं वर्तते भवति तत् कथम् एतत्र अहिंसा भवति इति श्रूयते तत्र कथम् हिंसा न भवति तत्र उत्तरं भवति यतोहि स्वयं एव प्रजापतिः स्वयं एव सूर्यदेवः अश्व भूत्वा एव तत्र स्वशरीरं स्वस्य कृते एव समर्पणं करोति एतदस्ति वैज्ञानिकत्वम् अत्र अश्व इत्युक्ते न तु कश्चन वास्तवदृष्ट्या अश्व अस्माकं दृष्टिपथे यद् आगच्छति तद् अश्व तस्मिन् अश्वविषय प्रसंगे कुत्रापि चर्चा न दृश्यते तत्र तु वास्तवदृष्ट्या आध्यात्मिकदृष्ट्या यदि वयं चिन्तयामश्चेत् अयम् अश्वः भवति एव सूर्यः स एव सार्वभौम राजा इदानीम् अश्वस्य लक्षणप्रसंगे यदि चिन्तयामश्चेत् अश्वमेधीयस्य यानि लक्षणानि निरूपितानि वर्तन्ते तानि आधिदैविकस्य जगतः सूर्यस्यैव सन्ति कथम् इत्युक्ते लक्षणानि सन्ति इत्युक्ते तत्र इतः पूर्वं वयं चर्चितवन्तः तत्र किम् अश्वस्य लक्षणं किम् अस्ति अश्वस्य लक्षणं भवति एव तत्र पूर्वोर्धभागः कृष्णः पश्चात्तनो भागः श्वेतः ललाटभागो भवति तत् किमपि वर्तते तत् कृष्णः इति भवति अनेन तत्र सूर्योदयात् सार्धघटित्रयं पूर्वमेव रात्रेः तमो भवति पूर्वस्यां दिशि सकटाकार ऊर्ध्वम् आकाशे व्याप्ता उषसः रश्मयो दृश्यन्ते इदम् अस्यस्य पूर्वतनो भागः कृष्णो भागः अनन्तरं ललाटे च श्वेतं लक्ष्यं भवति तत्र उषो अनन्तरं सूर्योदये सति प्रकाशो भवति अयम् अश्वस्य अपरो अर्धभागः भवति श्वेतभागः अनेन प्रकारेण तत्र अग्रे उषकालयुक्ता रात्रि भवति तदनु च सूर्यस्य प्रकाशः प्रचलति अनेन प्रकारेण सूर्यस्य अश्वस्य कृते यानि लक्षणानि निरूपितानि वर्तन्ते तानि सर्वाणि अपि सूर्यस्य कृते अपि निरूपितानि सन्ति अतः अयमेव अश्वः सूर्यः इति न तु विप्रतिपत्तिः पुनश्च पश्यतु अश्वस्य रसना प्रसंगे रसना कथम् इमाम गृभणं रसनामृतस्य इति मंत्रभागः श्रूयते मंत्रभागः श्रूयते 24तम अध्याये इमाम गृभणं रसनामृतस्य तत्र इमाम रसनामृतस्य पूर्वम् आयुषि विदतेषु कव्या सानो अस्मिन् ऋत आब बभूव ऋतस्य सामन् अरत्नि अत द्वादश अरत्नयः रसनायाः परिमाणं वर्तते 13 अति स्पष्टं भवति अत्र अरत्नि शब्देन 12 अंगुली परिमाणं भवति एव एक एव अरत्नि सूर्यस्य एकस्मिन् परिक्रमणे चन्द्रमसो 12 मासाः भवन्ति कदाचित् मलमासः आगच्छति चेत् तर्हि 13 मासाः सम्पद्यन्ते
द्वादकया बद्ध अयम सूर्यो भवति इति रसनामृतस्य इति कथनस्य अभिप्राय वर्तते। अस्य च रसनाम कथम न घृतेन अंजन्ति। घृतेन किमर्थम रसनाय अंजनं भवति? यतो हि श्रूयते स्मृतिकारैः कथ्यन् स्मृतिकारैः घृतं तेजो वै घृतं घृत नामकस्य दीपकस्य तेजस्विनं पदार्थस्य उपलक्षणं तेजो वै घृतम्। अर्थात सूर्यस्य अयं रसना कथं भवति, कथं दृश्यते? न प्रकाशेन दीप्ता भवति, तेजयुक्तो विद्यते। एतदर्थं सूर्यस्य ग्रहणं रसना रसनायाः द्वादश अरत्नयोः माध्यमेन एव भवति इति स्पष्टं वर्तते। अनन्तरम् अत्र पश्यतु, लौकिकदृष्ट्या यदि वयं पश्यामश्चेत् तर्हि तत्रापि श्रूयते तत्र सार्वभौम राज्ञः चतस्रः पत्न्यः तत्र अस्मिन् प्रसंगे उक्ताः वर्तन्ते। तत्र कथ्यन्ते चतस्रः पत्न्यः प्रसंगे महिषः अस्तु किं न श्रूयते वा? महिषी बबाता परिवृत्ता प्रगल्भा पालागल्या इति तत्र चतस्रः पत्न्यः उक्ताः। परन्तु पश्यतु, रामायणे रामचन्द्रस्य प्रसंगे यदि वयं पश्यामश्चेत् रामचन्द्रस्य चतस्रः पत्न्यः आसन् वा? यदि तर्हि यदि अश्वमेध यागस्य कृते एव ये राज्ञः भवन्ति तासां कृते यदि तेषां कृते यदि चतस्रः पत्न्यः यदि अपेक्ष्यन्ते चेत् तर्हि महिषी बबाता परिवृत्ता प्रगाला पालागल्याः इत्यादिभिः तर्हि अत्र तु रामचन्द्रस्य एका एव पत्नी आसीत्। तर्हि कथं स एव तत्र अश्वमेधयागः कृतः सम्पादितः? अत्र प्रश्नः आगच्छति। न, अत्र सूर्यस्य चतस्रः पत्न्यः विषये उक्ता। कथम् इत्युक्ते कथं नाताः पूर्व पश्चिमोत्तर दक्षिण रूपाः चतस्रो दिशः पूर्व पश्चिम पश्चिमोत्तर दक्षिण रूपाः चतस्रो दिशः एव भवन्ति सूर्यस्य चतस्रः पत्न्यः इति। तत्र कथं दतो हि अनेन प्रकारेण तत्र स्पष्टं वयं द्रष्टुं वयं शक्नुमः। यदि एकपत्नी अश्वमेधं चक्रुः, अनेन स्पष्टं भवति न तु येषाम् एव चतस्रः पत्न्यः सन्ति ते एव कर्तुं प्रभवन्ति, न स्वयम् एव राजा सम्राट् एव सार्वभौम राजा वर्तते सूर्यः, स एव अश्वमेध यज्ञं सम्पादयति। तर्हि सूर्यः यदि सम्पादयति चेत् तर्हि वयं ये यजमानः ते सूर्यः वा इति मनसि जिज्ञासा आगच्छति। ये यजमानः भवति यदा यज्ञं कार्यं कर्तुं प्रभवति, यदा यज्ञकार्यं कर्तुं गच्छति तस्मिन् समये सः साक्षात् एव सूर्यस्वरूपो भवति। एतदस्ति वैज्ञानिकत्वं। कथम् इत्युक्ते दशपूर्णमास प्रसंगेपि श्रूयन्ते अयं मन्त्रभागः। शकटारोहण समये विष्णुस्त्वाक्रमतामुरुवातायापः तग्गुं रक्षो यच्छन्तां पञ्च। तत्र शकटारोहणं करोति, कः करोति? स्वयं यजमानः करोति, परन्तु कथयति अहं न करोमि। कः करोति? स्वयं विष्णुः एव, विष्णुः त्वां क्रमताम्। पुनः यदा हविग्रहणं करोति तस्मिन् समयेपि कथयति हविग्रहणम् अहं न करोमि। हविग्रहणं कः करोति? देवस्य त्वा सवितुप्रासवेश्विनोर्बाहुभ्यां पूष्णहस्ताभ्यां सवितुः प्रेरणया अश्विनोः बाहुभ्यां पूषादेवस्य हस्ताभ्यां स्वीकरोमि। परन्तु स्वयमेव करोति
कथयति अहम न करोमि अनेन न्यायेन अस्मिन् जगति यदा कदा जह कोऽपि जनः स्वयं रामचंद्र भवति वा जह कोऽपि राजा चक्रवर्ती राजा यजमानं भूत्वा यज्ञ संपादनं करोति सः एव तस्मिन् समये यजमानो न भवति स एव तस्मिन् समये स्वयं एव सूर्यरूपो भवति। कथम इत्युक्ते इतः पूर्वं मया उक्तं सृष्टि विज्ञापयितुम् एव स्रौतयज्ञानां प्रकल्पना वर्तते। यम यज्ञ एते यज्ञाः ये सन्ति वैदिकयागाः ते सर्वेपि यागाः एव सृष्टि विज्ञापयितुमेव प्रवर्तन्ते तत्र नास्ति कोऽपि सन्देहस्य अवकाशः। तत्र अश्वमेधयागस्य कालः वर्तते एव वर्षात्मकम् एकवर्षं यावत् अयं यागः प्रचलति। कथम् इत्युक्ते यतोहि एकवर्षेण तत्र परिभ्रमणं भवति सूर्यस्य परिभ्रमणं कदा भवति कथं भवति ते एकवर्षेण भवति सौरवर्षं भवति। एतदर्थं सूर्य अश्वमेधयागस्य अपि कालो वर्तते एव एकवर्षः। तत्र अश्वस्य रक्षणार्थम् रक्षकाः अपि भवन्ति। अश्वस्य रक्षायै मार्गे प्राप्तां बाधां दूरीकर्तुं शतचतुष्टयं शस्त्रास्त्र संपन्नानां कवचीनां राजपुत्रादीनां विधानमपि सूर्यस्य विधानमपि दृश्यते। अत्रापि एते जे सन्ति रक्षकाः अश्वस्य रक्षायै एव गच्छन्ति ते भवन्ति सूर्यस्य रक्षणार्थं के गच्छन्ति ते सूर्यरश्मयः। सूर्यरश्मीनाम् एव निदर्शनं सूर्यस्य रश्मयः एव सूर्यस्य रक्षकाः। सूर्यरश्मीनां माध्यमेन सूर्यः रश्वासादनं करोति। रश्वासादनं रसग्रहणं रसप्रदानं च रसप्रदानमपि करोति। एतदर्थम् अत्र ऋग्वेदेपि अस्मिन् प्रसंगे श्रूयते युक्ता यस्य हरयः शतादश अत्र सहस्रविधानं रश्मीनां त्रयो भेदाः तत्र वर्तन्ते। कथम इत्युक्ते तस्मिन् प्रसंगेपि आचार्य यास्केन अपि उक्तं तत्तिस्र एव देवता इति नैरुक्ताः वदन्ति। कथम इत्युक्ते अयं लोकः पृथ्वीलोकः अस्य देवता भवति अग्निः, अन्तरिक्षलोकस्य देवः भवति वायुः, द्विलोकस्य देवः आदित्यः। स एव एक एव देवः रूपो प्रतिरूपो बभूव इति न्यायेन अयमेव अश्वः कदाचित् पृथ्वीरूपेण कदाचित् अन्तरिक्षरूपेण कदाचित् द्युलोकरूपेण अर्थात कदाचित् अग्निरूपेण स्तूयते कदाचित् वायुरूपेण स्तूयते कदाचित् सूर्यरूपेण स्तूयते। तस्य प्रमाणमपि मंत्रभागे दृश्यते। तस्य प्रमाणरूपेण एकः मंत्रः श्रूयते। शुक्लयजुर्वेदस्य काणुसंहितायां मंत्रः वर्तते एव। कथं वायुष्ट्वा पचतैः एव अन्यसितैः ग्रीवच्छागैः न्यग्रोधश्च समसैः सल्मिलैर्वृद्ध्या एषस्य रथ्यो वृषा षड्भि इति मंत्रभागः वर्तते ब्रह्मणा इति। अत्र कथयति अयम् अश्वः कथं पवित्रं भवति। अश्वस्य प्रोक्षण प्रसंगे अयं प्रसंगः आगच्छति। अश्वस्य प्रोक्षण प्रसंगे प्रोक्षणं कथं भवति जलेन भवति। जलेन एव अश्वस्य प्रोक्षणं भवति। परन्तु अत्र मंत्रभागः श्रूयते अश्वस्य उत्पत्ति प्रसंगे। अश्वस्य उत्पत्ति कथं जाता अश्वस्य उत्पत्ति प्रसंगे तत्र मंत्रभागः श्रूयते। अश्वस्य उत्पत्तिः जलातेव तत्र अश्वस्य उत्पत्तिः जाता। तर्हि अश्वस्य उत्पत्तिः यदि जलातेव तत्र उत्पत्तिः भवति चेत् तर्हि प्रोक्षणस्य का आवश्यकता। कथं जलं तत्त्वं भवति एव तत्र। अत्र वैज्ञानिकदृष्ट्या यदि वयं चिन्तयामश्चेत् जलतत्त्वं भवति एव ऋणात्मकतत्त्वम्।
धनात्मक तत्त्वं भवति अश्वतत्त्वं मित्रतत्त्वम् अग्नितत्त्वं किं वर्तते मित्रतत्त्वं वृषा वै अग्निः आदित्यतत्त्वं भवति तत्र मित्रतत्त्वं वा धनात्मकतत्त्वं धनात्मकं जलं भवति ऋणात्मकम् अग्नि सोमात्मकं जगत् मित्रावरुणं सुक्तं मित्रावरुण सुक्ते किं भवति मित्रतत्त्वं भवति पुरुषतत्त्वं ऋणं तत्र धनात्मकं वरुणतत्त्वं भवति ऋणात्मकं ऋणात्मकं धनात्मकं च तत्त्वं प्राणतत्त्वात् सर्वथा भिन्नं कथम् इत्युक्ते धनात्मकं तत्त्वं भवति मित्रं नाम सूर्य इत्युक्ते अश्वः वरुणस्य भवति ऋणात्मकतत्त्वभूतः ऋणात्मकतत्त्व इत्युक्ते जलतत्त्वम् आर्यमा तत्र परन्तु तस्य जलतत्त्वस्य अर्थात् अग्निर्हश्च वृषभश्च धेनुः इति ऋग्वेदस्य मन्त्रभागस्य श्रवणेन स्पष्टं भवति आर्यमा भवत्येव तत्र समन्विततत्त्वं मध्यस्थभूमिकां संसाधयति येन अस्य जगतः उत्पत्तिर्जायते अर्थात् प्रकृतिपुरुषात्मकं जगत् इत्यत्र प्रकृतिपुरुषात्मकं इत्युक्ते सृष्टि जायते क्षोभ उत्पादनार्थं के गुणाः आवश्यकाः तदर्थमेव तत्र यथा मित्रवरुणं भवति तथा आर्यमणं भवति आर्यमणतत्त्वं भवति मध्यतत्त्वं वर्तते तत्र अस्मिन् प्रसंगेपि वेदे चर्चा श्रूयते मित्रावरुणयोः सम्बन्धः विशेषतः सूर्यसहितो भवति मित्रपक्षः विशेषरूपेण आनन्दितः भवति स्वशक्तेः विक्षेपमाध्यमेन तथा भवति तथा स्वयमेव जलतत्त्वं भवति वसिष्ठतत्त्वं तत्र अपरपक्षः भवति अगस्त्यतत्त्वम् इत्युक्ते अगस्त्यतत्त्वं नाम अग्नितत्त्वं मित्रतत्त्वं प्रोटॉन न्यूट्रॉन इति परिभाषा शब्दोपेतः मित्रावरुण शब्दतत्त्वभूतः शक्तिविशेषः अपरशक्तिविशेषं सम्मिलयति येन सृष्टि कार्य संपादने एवं च यथा कार्य समृद्धौ मित्रावरुण तत्त्वं सर्व कार्य साधकं भवति एतदस्ति अश्वमेधजागस्य वैशिष्ट्यं कथम् इत्युक्ते अश्व इत्युक्ते सूर्यः आदित्यः इत्युक्ते मित्रतत्त्वं तस्य प्रोक्षणं भवति केन न जलेन तदस्ति वरुणतत्त्वं वा ऋणात्मकतत्त्वम् अतः वरुणरूपाः ये सन्ति तेषां सम्मेलनं यदा भवति मित्रतत्त्वेन सह तदा इयं सृष्टिः सञ्जाता इयं सृष्टिः कदा जाता कथं वा जाता कोऽपि वक्तुं न शक्यते परन्तु स्वयं प्रजापतिः कथयति अहं प्रजापतिरेव पशुः इत्युक्ते प्रजापतिरेव पशुः अग्निरेव पशुः वायुरेव पशुः आदित्यरेव पशुः अर्थात् पशुः आदित्यः अपि पशुः प्रजापतिरेव पशुः प्रजापतिः प्रजान् सृष्ट्वा स्वयं प्रजाभ्यः कथयति त्वमपि प्रजावान् भव केन यज्ञ संपादनेन कथम् इत्युक्ते तत्र यतो हि द्रव्यस्य संयोगः भवति अग्निना सह तदा किं भवति वृष्टिर्जायते अग्नौ प्रास्ताहुति सम्यक् आदित्यम् उपतिष्ठति आदित्यात् जायते वृष्टिः वृष्टेः अन्नं तथा प्रजा एतदर्थं ताण्ड्य ब्राह्मणेपि ताण्ड्य महाब्राह्मणेपि तत्र अस्मिन् प्रसंगे चर्चा श्रूयते प्राण अपानौ अस्माकं यत् शरीरतत्त्वम् अश्वतत्त्वं वर्तते तत् भवति प्राणतत्त्वम् अस्मिन् प्रसंगे अस्तु तत्र अनन्तरं भवत्येव किम् अश्वस्य सर्वाङ्गानां रज्जुभिर्बन्धनं भवति रसनामृतस्य इति प्रसंगः श्रूयते खलु अत्र रज्जुभिः बन्धनं भवति अत्र रज्जु इतः पूर्वं मया उक्तं रज्जूनां तत्र रज्जु इत्युक्ते सूर्यरश्मयः सूर्यरश्मीनां माध्यमेन एव सूर्यस्य बन्धनं भवति कदाचित् सूर्यस्य एका रश्मि सा रश्मि चन्द्रमसः परिपतति सूर्यस्य एका रश्मि नाम्ना सुषुम्ना इति नाम्ना रश्मि वर्तते सा रश्मि चन्द्रस्य उपरि पतति एतदर्थं सा रश्मि शीतला अस्ति एतदर्थं चन्द्रस्य
किरणं चन्द्रतः आगच्छति किरणं अस्माकं कृते शीतलं प्रयच्छति, शीतलं भवति, शीतलदायकं भवति। किमर्थम् इत्युक्ते यतोहि सूर्यस्य एका रश्मि अस्ति, सा रश्मि सुषुम्ना नाम्ना रश्मि अस्ति, सा रश्मि शीतला अस्ति, अतः सूर्यस्य किरणमपि शीतलं भवति। अतः परन्तु लोकदृष्ट्या यदि वयं चिन्तयामश्चेत् अश्वमेधयागकर्मणि किं भवति, अश्वस्य बन्धनं ये कुर्वन्ति तेषां सह युद्धं भवति, युद्धानन्तरं तेषां सकाशात् धनं स्वीक्रियते। इदमपि सृष्टियज्ञस्यैव घटनायाः स्मारकं भवति। कथम् इत्युक्ते सूर्यः स्वरश्मिभिः मेघानेव विच्छिद्य जेन जेन प्रदेशेन सम्बोधो भवति तस्मात् प्रदेशात् स्व तेजसा एव रसान् एव गृह्णाति। एतदर्थं तत्र अस्माकम् अयमेव प्रसङ्गः आगच्छति अश्वमेधयाग प्रसङ्गे। अश्वं विजित्य अश्वस्य बन्धनं यः करोति तस्य सकाशात् वा तेन साकं युद्धं कृत्वा एव तस्य सकाशात् तद्धनं गृह्णाति इति प्रसङ्गः वर्तते। तदपि स एव प्रसङ्गः अपि अत्र सूर्यदेवेन साकं सामञ्जस्यं स्थापयति। पुनः लौकिक यदि वयं पश्यामश्चेत् मुख्यरूपेण लौकिक अश्वस्य शृङ्गाणि एव न भवन्ति। लौकिक अश्वस्य शृङ्गो भवति वा, अश्वस्य शृङ्गः कुत्रापि न दृश्यते। परन्तु ऋग्वेदस्य एकस्मिन् मन्त्रे अश्वस्य शृङ्गप्रसङ्गे चर्चा श्रूयते। ऋग्वेदस्य एकस्मिन् मन्त्रे चर्चा श्रूयते अश्वस्य किमस्ति शृङ्गं वर्तते। कथं मन्त्रभाग वर्तते ऋग्वेदस्य प्रथममण्डले 163तम सूक्तस्य 11तमे मन्त्रे अयं मन्त्रभागः तत्र प्रतिपादयति यत् सूर्यस्य शृङ्गं वर्तते। सूर्यस्य तु यदीप्यमानानि गमयन्ति शृङ्गाणि तस्य रश्मयः। सूर्यस्य रश्मयः एव भवन्ति एव शृङ्गाणि, सूर्यस्य शृङ्गाणि। अश्व इति सूर्यः अश्वः, सूर्यः यदि अश्वः चेत् तर्हि तस्य शृङ्गाणि एव भवन्ति एव तस्य एव रश्मयः। अनेन प्रकारेण तत्र मुख्यरूपेण अश्वमेधे मुख्यरूपेण सूर्य एव अश्वरूपेण स्वीक्रियते, न तु लौकिकः पशुः। इदानीं पश्यतु वैज्ञानिकदृष्ट्या इदानीं अश्वमेधयागे ब्रह्मोदय प्रसंगे यदा ब्रह्मोदय प्रसंगः आगच्छति तस्मिन् समये अश्वस्य आवाहनं भवति। कथं क्रीडार्थं केचन जनाः आक्षिपन्ति, कथयन्ति अश्वमेधयागे तत्र कहाळं श्रूयते, कहाळमुत्वा तत्र मुखस्य अपवित्रं भवति, मुखम् अपवित्रं भवति, शरीरम् अपि अपवित्रं भवति। शरीरम् अपवित्रं भवति चेत् कथं तत्र वयं कर्तुं शक्नुमः। तत्रापि वेदेपि अस्मिन् प्रसङ्गेपि चर्चा श्रूयते यत् अश्लीलभाषणम् अनन्तरम् एकः मन्त्रभागः अपि दृश्यते। दधिक्रावणो अकारिशं जिष्णु रसवाजिनः सुरभिनो मुखाकर्पण आयुगुंखिता रिखत। मन्त्रभागः अपि स्वीकरोति। दधिक्रावणः अर्थात दधिक्रावणा अश्वः तादृशस्य जिष्णोः जयनशीलस्य बाजिन वेदनवत अश्वस्य संस्कारार्थम् एतावत् पर्यन्तं मया यत् अश्लीलभाषणं कृतं तत्सर्वम् अकारस्म। तत्सर्वम् एव निवर्तयितुम् अस्माकं मुखानि अश्लीलभाषणेन प्राप्तानि अशुचीनि जातानि तत् सुरभिणी तथा सौरभ्ययुक्तानि
कर्तुम एव इदानीं तत्र एतद् अस्य मन्त्रस्य एव अहं ग्रहणं करोमि। अर्थात दधिक्रावणो ओकारिकं जिष्णु शिवाजिनः शोभिनो मुखाकरत। अतः प्रश्न आगच्छति, कोऽपि जनः कं मारयति कथयति तस्य ताडनं मया कृतं वा तस्य हननं मया कृतं, अनेन मम दोषः सञ्जातः, इदानीम् अहं प्रायश्चित्तं करोमि। तर्हि ग्राह्यं भवति वा? तर्हि अश्लीलभाषणस्य प्रयोजनं किमस्ति? यदि अश्लीलभाषणेन मुखम् अशुद्धिं भवति चेत् तर्हि तत्र मुखस्य शुद्धिकरणार्थं पुनः यदि प्रायश्चित्तम् अपेक्षितं चेत् दधिक्रावण इति मन्त्रस्य जपं यदि अपेक्षितं चेत् तर्हि अश्लीलभाषणस्य किमस्ति प्रयोजनं? का प्रयोजनीयता वर्तते अश्लीलभाषणस्य इति तत्र मनसि जिज्ञासा आगच्छति। तदपि तत्रापि वैज्ञानिकत्वं दृश्यते। कथं तत्रापि वैज्ञानिकत्वं दृश्यते? कामशास्त्रदृष्ट्या यदि वयं पश्यामश्चेत् कामशास्त्रे वात्स्यायनेन यत्किमपि प्रतिपादितं तत्सर्वं यदि वयं पश्यामश्चेत् अश्वमेध जाग प्रसंगे तत्र अम्बे अंबिके अम्बालिके नमानयति कश्चन इति मंत्रभागतः आरभ्य अत्र दधिक्रावणं जतभरीणो जवमस्ति न पृष्ठं बहुमन्यते इत्यन्तं यावत् ये ऋत्विजः भवन्ति ते पत्न्या साकं परस्परम् आमन्त्रयन्ति, तत्र परस्परं वार्तालापं कुर्वन्ति। तस्मिन् प्रसंगे ते कथयन्ति कथम् एव तत्र काम वात्स्यायनेन प्रणीतं कामसूत्रं तत्र प्रतितं वर्तते। तत्र किम् अस्ति कामतत्त्वस्य रहस्यं तत्सर्वम् एव निगूढतत्त्वम् अत्रापि सन्निवेशितं दृश्यते। अत्र गणानान्त्वा गणपतिं हवामहे प्रियाणान्त्वा प्रियपतिं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमदासि गर्भधम। वास्तव दृष्ट्या पश्यामश्चेत् गण इत्युक्ते समूह, समूहानां पति, पति इत्युक्ते नायकः, समूहानां पति नायकः, अस्मात् जगतः पति नायकः कः? सूर्यः, आदित्यः, अग्निः, वायुः, स एव नायकः। तस्य आवाहनं क्रियते अस्माभिः, न तु अश्वस्य लौकिकस्य आवाहनम् अस्माभिः न क्रियते। तस्य आहमदानि गर्भधमा त्वमदासि गर्भधम ता उभौ चतुरः पद संप्रसारय। अर्थात इदानीं लौकिक दृष्ट्या पश्यतु कदाचित् सहितं वा अश्वेन सह कस्यचिदपि कन्यकायाः तत्र रतिक्रीडा भवति वा? तर्हि अत्र यदि दृश्यते चेत् तर्हि असमीचीनं वा समीचीनम्? अत्र असमीचीनं नास्ति, समीचीनं, परन्तु लौकिकदृष्ट्या यदि वयं चिन्तयामश्चेत् असमीचीनं। यदि वास्तविकदृष्ट्या यदि वैज्ञानिकदृष्ट्या वयं चिन्तयामश्चेत् तर्हि समीचीनं। कथम् इत्युक्ते यतो हि स्वर्गलोके प्रणुर्वाथां वृषा बाजी रेतोधा रेतो दधातु। स्वर्गलोके कस्य स्थितिः भवति? अश्वस्य वा सूर्यस्य? द्युलोकः अस्य देवता भवति आदित्यः सूर्यो वा, स एव आदित्यः रेतधा रेतस्य धारणं करोति वा रेतं रेतो दधातु रेतस्य धारणमपि करोति, स अपि रेतसेचनं कर्तुं समर्थः, रेतसेचने स एव समर्थः। एतदर्थं श्रूयते वृषा वै आदित्यः, वृषा वै आदित्यः। किमर्थम् इत्युक्ते वृषा इत्युक्ते पुरुषः, स एव पुरुषः सेचन समर्थः, स एव पुरुषः बाजीरूपेण अर्थात अश्वरूपेण एव स्तूयते। यतो हि स किं करोति? रेतं प्रयच्छति। तत्र बीजं वा शक्ति बीर्जस्य एव दाता वर्तते, शुक्रस्य एव सः कर्ता वर्तते। रेतो बीर्जं ददातु। तदर्थमेव अत्र जे चतस्रः नार्यः भवन्ति राज्ञः, ते कथयन्ति हे अश्वः हे आदित्यः रेतो नाम बीर्जं दधातु। कथं नाम मद्योनौ।
अर्थात अस्माकं शरीरे योनि इत्युक्ते उत्पत्तिस्थल अस्माकम् उत्पत्तिस्थल अस्माकं शरीरं गठनं कथं भवति सूर्यस्य किरणेन तदर्थमेव वैज्ञानिकजनाः कथयन्ति तत्र विटामिन् डी इत्यस्य न्यूनं जातं तस्य शरीरे विटामिन् डी इत्यस्य अभावो परिलक्ष्यते कथम् इत्युक्ते जतो हि वृषा इत्युक्ते चेतन समर्थः एव अयम् एव अश्वः स एव आदित्यः कदाचित् अग्निरूपेण स्तूयते कदाचित् आदित्यरूपेण स्तूयते कदाचित् वायुरूपेण स्तूयते स एव तस्यैव आदित्यस्यैव आवाहनं भवति न तु लौकिक अश्वस्य कदाचित् अश्वस्य रक्षणं कर्तुमेव तत्र प्रार्थना वर्तते अश्व भवतां वा भवतः रक्षणं कुर्वन्तु के कुर्वन्ति के करिष्यन्ति जे देवाः भवन्ति तेपि भवतः रक्षणं कुर्वन्तु जे वनस्पतयः सन्ति तेपि भवतः रक्षणं कुर्वन्तु जे पक्षिणः सन्ति तेपि भवतः रक्षणं कुर्वन्तु जे च सन्ति अस्माकं जीवजगतः सर्वे जन्तवः तेपि रक्षणं कुर्वन्तु अत्रापि वैज्ञानिकता विद्यते कथम् इत्युक्ते अर्थात सूर्यस्य रक्षणं कथम् अस्माभिः कर्तुं शक्यते जतो हि सूर्यः भवति एव दोषनाश अस्माकं प्रकृतेः संरक्षकः तस्य रक्षणमपि अस्माभिः अवश्यमेव करणीयम् अग्नेः सुरक्षा वायोः सुरक्षा एवं आदित्यस्य सुरक्षा इत्युक्ते प्रकृतेः सुरक्षा या प्रकृति दृश्यते सा प्रकृति अस्माभिः रक्षणीया एतदर्थं न तो प्रकृति रूपा जा शक्ति रूपा तस्या रक्षणम् अस्माभिः कर्तव्या अपि च अश्वस्य इत्युक्ते अग्निस्वरूपस्य अश्वस्य सूर्यस्वरूपस्य अश्वस्य वायुस्वरूपस्य अश्वस्य अपि रक्षणम् अस्माभिः अवश्यमेव करणीयम् इदानीं जनाः चिन्तयन्ति परिवेश संरक्षणार्थं परिवेश सन्तुलनं कथं भविष्यति तत्रापि मन्त्रभागः श्रूयते कथं तत्रापि मंत्रभागः अस्मिन् प्रसंगे बहवः मंत्राः अस्मिन् प्रसंगे श्रूयन्ते परन्तु अग्रे चालयामः तदनन्तरं पश्यतु अस्य एव अश्वस्य संज्ञापनम् अनन्तरं शुचिभिः गायत्र्यादि छन्दैः शुचिभिः द्वाभ्यां ऋग्भ्यां तत्र किं भवति बद्धं भवति शुचिभिः तत्र किं भवति विशेषणं क्रियते भेदनं भवति किमर्थं भेदनस्य का आवश्यकता किमर्थम् इत्युक्ते भेदनस्य आवश्यकता एतदर्थं भवति जतो हि अयं सूर्यः हयव भवति अश्वः तस्य ग्रहणम् अस्माभिः क्रियते तस्य ग्रहणम् अस्माभिः क्रियते जतो हि तस्य ग्रहणं नाम सूर्यस्य रश्मि माध्यमेन वयं सूर्यस्य अर्थात् सूर्यस्य ग्रहणम् अस्माभिः क्रियते अश्वस्य प्रसंगे इदानीम् आगच्छति ब्रह्मोद्य प्रसंगः ब्रह्मोद्य प्रसंगे आदौ कथयति होता प्रश्नं पृच्छति अष्टादश रुच अस्मिन् प्रसंगे आगच्छति ब्रह्मोद्य प्रसंगे परस्पर संवादो भवति होता अध्वर्यं चतुरः प्रश्नान् पृच्छति होता नामक ऋत्विकी अध्वर्यं प्रति चतुरः प्रश्नान् पृच्छति कस्मिन् एकाकी चरति कः असहाय भूत्वा एकाकी चरति नाम गच्छति कस्मिन् विनष्टः सन् पुनर्जायते अर्थात पुनः उत्पद्यते किंचित् हिमस्य भेषजं भेषजं नाम औषधं किंचित् आवापनं महत इति प्रसंगे तत्र कथयति अत्र सूर्यः एव सूर्यः स एव अश्वः असहाय भूत्वा गच्छति अत्र पुनः असौ वा आदित्य एकाकी चरति पुनः चंद्रमा क्षीणः पुनः जायते वर्धते अथ चंद्रमा वै जायते पुनः आयुरेवा अस्मिन् असन्धति इति तत्र श्रूयते वेदे हिमस्य भेषजानि हेमस्य भेषजं नाम अग्निः अग्निः अनेन अग्निः भवति हेमस्य भेषजम् अग्निर्वै हेमस्य भेषजम्
अयम वै लोक आवपनम, अयम लोक इत्युक्ते पृथ्वीलोक भूमिलोक, अयम भूमिः आवपनम अनेन वपनम क्रियते अस्माभिः, अर्थात अनेन प्रकारेण तत्र प्रसंग चलति। पुनः अध्यर्जु पृच्छति होता था किम सूर्य सम ज्योति, सूर्य सम ज्योति किम से समुद्रम सम सरः, समुद्रम समम समुद्र समम सरः किम, किम से पृथिवी वर्ष्यम पुनश्च कस्य मात्रा वा कस्य परिमाणम न विद्यते। एतेषां चतुर्णां प्रश्नानां उत्तराणि अपि ददाति होता। कस्य माता तत्र होता किं कथयति, सूर्य समम ज्योतिः ब्रह्म अस्ति, सूर्य सम ज्योति ब्रह्म अस्ति। तर्हि ब्रह्म कः, अग्निवायुरभिभ्यस्तु त्रयं ब्रह्म सनातनम दुदोह यज्ञ सिद्ध्यर्थम ऋग्जगुषाम लक्षणम। अग्नि वायु आदित्यः त्रय ब्रह्म, परंतु वास्तविक दृष्ट्या यदि वयं पश्यामः तो अग्निरेव एक, अग्निरेव एका देवता, स एव अग्निः पृथ्वी रूपेण वा पार्थिवाग्नि रूपेण स्तूयते, अंतरिक्षे लोके विद्युत रूपेण एवं द्युलोके सौराग्नि रूपेण। भवतु नाम भिन्न दृष्ट्या यदि वयं चिन्तयामः चेत् त्रयं ब्रह्म, त्रयाणां ब्रह्म, एक ब्रह्म द्वितीय नास्ति, परन्तु भेद दृष्ट्या त्रिषु लोकेषु भिन्नं भिन्नं एतेषां स्वरूपं वर्तते। वास्तव दृष्ट्या तु एक एव ब्रह्म न द्वितीय अस्ति। अतः ब्रह्म एव ज्योतिः, सूर्य समं ज्योतिः नाम ब्रह्म। अर्थ अंतरिक्षं भवत्येव समुद्र समं सरः, सरं वर्तते। यतो हि कथम् इत्युक्ते, यतो हि अंतरिक्षात् वृष्टिः भवति, वृष्टिः कथं भवति, अंतरिक्षात् भवति। अग्नौ यत् किमपि दीयते तर्हि आदित्यलोकं गच्छति, अंतरिक्षलोकं गच्छति। एलोके एसिड् इत्यस्य उत्पत्तिर्जायते घृतस्य संस्पर्शेण। अग्नौ घृतस्य गवां घृतस्य संस्पर्शेण यदि वयं तत्र खादिरवृक्षस्य वा किं पलाशवृक्षस्य शाखायां यद् समिधं गृहीत्वा हवनं कुर्मश्चेत् तर्हि तत्र अनेन द्रव्येण संयोगेन तत्र किं भवति, एलोक एसिड् इत्यस्य उत्पत्तिर्जायते। एलोक एसिड् उपरि गत्वा तत्र ओजन लेयर्, ओजन स्तरस्य वृद्धिं करोति, येन ते आदित्यात् संगृहीतं वा इन्द्रस्य किं भवति, इन्द्रस्य कार्यं किम् अस्ति, रस वृत्रवध जात काच बलकृतिः इन्द्रकर्मेव। तर्हि इन्द्रकर्म किम् अस्ति इत्युक्ते रसादानं, रसग्रहणं भवति आदित्यस्य, रसवितरणं भवत्येव, रसग्रहणं भवत्येव इन्द्रस्य, रसवितरणं भवत्येव आदित्यस्य। अनेन प्रकारेण भवत्येव अंतरिक्षं भवत्येव समुद्र समं सरः। जतो हि वृष्टिः भवति पृथिव्याः सकाशात् इन्द्र एव वर्ष्यान् बृहत्तरः विद्यते। एतदर्थं तत्र उत्तरं भवत्येव अंतरिक्षं समुद्र समं सरः। तर्हि कस्य मात्रा न विद्यते, मात्रा तु भवत्येव, सर्वेषां मात्रा भवति, समुद्रस्यापि मात्रा भवति, परन्तु कस्य मात्रा नास्ति, न गोसु मात्रा न विद्यते, गोसु मात्रा नास्ति। किमर्थम् इत्युक्ते गोसु मात्रा किमर्थं न विद्यते इत्युक्ते गोतत्वं तत्र घृतं कृतम् आगच्छति दुग्धादेव। अतः घृतेन किं जायते, वृष्टिः जायते, वृष्टेः किं भवति, अन्नं भवति, अन्नात् प्रजाः जायन्ते। एतदर्थं गोः मात्रा न विद्यते। किमर्थं, तत्र यज्ञधारकत्वात्। पुनः चत्वारः तत्र ऋग्भिः गौतु अध्वर्यो प्रति संवादं करोति। सा कथयति कास्मित् पूर्वचित्ति, पूर्वचित्ति का, किग्मुसित् बृहद्वयः, बृहद्वय कास्मित् पीळि पीळा, पीळि पीळा कास्मित् का, पुनः का आसीत् पिसंगिला, पिसंगिला का। तत्र उत्तरं कथयति द्यौ इति पूर्वचित्ति, पूर्वचित्ति द्यौ इति शब्देन वृष्टिलक्षणम् इत्युक्ते द्यौ
द्यौरेव वृष्टिः जायते तत्र पूर्वचित्ती दिवमेव वृष्टि संबंधे तत्र पूर्वचित्ती अश्वः भवत्येव बृहद्वयः अत्र वैज्ञानिकत्वं दृश्यते। अश्वः भवत्येव बृहद्वयः अश्वशब्देन अश्वमेधो अत्र लक्ष्यते। अश्वमेधेन वयसेन वा स्वर्गमारोहति इत्यत्र अश्वमेधो नाम वयः अबति इति अभिः अत्र अश्वमेधो वयः मेध नाम अन्नम जतो हि अश्वमेधेन अन्नानि जायन्ते अन्नानाम् उत्पत्तिर्जायते तस्य उत्पत्तिकर्ता स्वयमेव आदित्यः आदित्यः स्वयमेव रसग्रहणं कृत्वा स्वयं रसरूपेण पृथिव्याम् आगच्छति। ये जीवपुरुषाः अश्वरूपाः भवन्ति ते एव अश्वस्य ग्रहणं कृत्वा एव विचरन्ति। अतः श्रूयते जत् पिण्डे तत् ब्रह्माण्डे जत् ब्रह्माण्डे तत् पिण्डे जीव ब्रह्मैव नापर इति जत् मन्त्रभागः श्रूयते तत् सत्यमेव। अयमेव अश्वः कदाचित् अन्नरूपेण अस्माकं पृथिव्याम् आगच्छति तम अन्नं स्वीकृत्य जीवाः पुनः अश्वं भूत्वा एव तत्र अग्नि अन्नरूपेण एव पुनः आगच्छन्ति। अतः यत्किमपि प्रतिपादितं वर्तते आचार्य यास्केन निरुक्तग्रन्थे यत् प्रतिपादितं जायते अस्ति विपरिणमते वर्धते अपक्षीयते विनश्यति पुनः जायते सा एव प्रथा सा एव परंपरा अत्रापि श्रूयते। अतः अवतिथि अव नाम अभि नाम पृथिवी पृथिव्या सकाशात् एव तत्र पृथिवी नाम का पृथिवी न पीली पीला एव पृथिवी किमर्थं पीली पीला पृथिवी न वृष्ट्या किं भवति भूः पीली पीला भवति पीली पीला नाम स्निग्धा भवति सिक्ता भवति अस्याः पृथिव्याः स्निग्धा कारणं किं भवति यतो हि पृथिव्यां यदि वृष्टिं भवति चेत् तर्हि पृथिवी स्निग्धा भवति यदा पृथिवी स्निग्धा भवति तदा अन्नानि जायन्ते वृक्षाणि ओषधयः उत्पद्यन्ते। अतः यदा पीलिपीला पृथिवी स्निग्धा भवति तदा किं भवति श्रीर् जायते श्रीर् वै पीलिपीला श्री नाम लक्ष्मीः। अतः श्री शब्देन भूः श्री इत्युक्ते भूः भू संपत्ति लक्ष्मी। रात्रि कः न रात्रि का नाम रात्रि नाम पिशंगिला रात्रि पिशंगिला आसीत् पीसम इति रूपम नाम पीसम नाम रूपम गिलति आच्छादयति रात्रौ किमपि न दृश्यते सर्वम् आच्छादितं भवति किमपि दृष्टिभागे न आगच्छति। अतः पीसम नाम रूपम गिलति इति पिशंगिला जतो हि रात्रौ सर्वाणि एव रूपाणि अंतर्भवन्ति एतदर्थं तत्र श्रूयते रात्रि वै पिशंगिला। अतः कथयति अहं त्वां पृच्छामि किं पृच्छामि यदा विष्णु यज्ञम् अकरोत् तेषु गार्हपत्य आहवनीय दक्षिणाग्निषु जागकुण्डेषु समस्तं विश्वं सर्वं भूतजातं वा प्रविष्टम आसीत् नो वा। अस्य प्रश्नस्य उत्तररूपेण उद्गाता किं कथयति जेषु त्रिषु पदेषु विश्वं भुवनम् आविशति तत् त्वया पृष्टं तेषु तेषु पदेषु गार्हपत्यादिषु त्वया सह अहमपि अस्मि। अत्र पश्यतु अत्र गुरुचरणाः अपि सन्ति एते सन्ति मम गुरुचरणाः प्रातः स्मरणीया प्रोफेसर हरकृष्ण सत्पथि महाभागाः तेपि जानन्ति सर्वदा एव कथयन्ति यत्र कुत्रापि गच्छन्ति तत्र अयं मन्त्रभागः ते उच्चारयन्ति त्रीणि पदा विचक्रमे त्रेधा निदधे पदम् समूढमस्य पाग्ं श्रे स्वाहा इति अयं मन्त्रभागः विष्णुदेवस्य वर्तते। अतः त्रीणि पदा विचक्रमे त्रेधा निदधे पदम् समूढमस्य पांसुरे अत्र पांसुरे इति शब्दस्य अर्थो भवति अणु विशेषः यदा अणुः विखण्डितं भवति तदा परमाणु भवति पांसुरे इति शब्दस्य अर्थो भवति अणुविशेषः। त्रीणि पदा इत्युक्ते विष्णोः पादत्रयं वर्तते भूलोकः भुवलोकः अन्तरिक्षलोकः भुवलोकः अन्तरिक्षलोकः स्वर्लोकः भूर्भुवः स्वः। अत्रापि
मित्र तत्वं वरुण तत्र उदासीन तत्वं प्रेरक तत्वं एवं किम उभयं तत्र तत्वत्रयं वर्तते सत्वरजतम इति भेदेन तत्र गार्हपत्य आहवन्य दक्षिणाग्नि कुंडेषु एव तत्र विश्व यत्किमपि भूतजातं विद्यते तत्सर्वम् एव निहितम् अस्ति। कस्य आदौ सृष्टिर्जाता इति वक्तुं वयं न शक्नुमः। पृथिव्याः सृष्टि आदौ जाता वा अन्तर्लोकस्य वा द्युलोकस्य। ततो हि अत्र कथयति अहमपि त्रिषु पदेषु गार्हपत्यादिषु त्वया सह अहमपि अस्मि इति यजमानः स्वयमेव कथयति। अतः यत्र समस्तं जगत् आहवन्यादिषु कुण्डेषु लीनम् अभवत् तत्रैव अहमपि यज्ञं कर्मं कुर्वन् अस्मि परन्तु झटति एव पृथिव्यादि लोकानां भ्रमणं विधाय आगच्छामि ततश्च वक्ष्यामि अस्मिन् सन्दर्भे इति भावः। तत्र अंतःकरणेन इंद्रियेण मनसा सर्वं ज्ञात्वा अहं भवन्तं वक्ष्यामि इति भावः। कथमित्युक्ते अत्र कथनस्य अयमेव अभिप्रायः विद्यते यत् जगतः सर्वत्र एव जीवरूप ईश्वरः विद्यते स एव परमात्मा पुरुषः सर्वव्यापकः स एव अस्वरूपः कालो गच्छति धीमतां स एव कालः स एव अश्वः स एव सर्वव्यापकः भवति। पुनश्च उद्गाता अस्मिन् प्रसंगे ब्रह्मणेव प्रश्नं करोति हे ब्रह्मन् अहं पृच्छामि यत् आत्मरूपः पुरुषः सांख्य पुरुषो वा केषु तत्त्वेषु वर्तते तथा च तस्मिन् पुरुषे कानि कानि तत्त्वानि निहितानि सन्ति। उद्गातः नामक ऋत्विक अस्मिन् प्रसंगे कथयति पंचस्वन्ता पुरुष आविवेश तान्यन्ता पुरुषे अर्पितानि एतत्त्वात्र प्रतिमन्वानो अस्मि न मायया भवस्योत्तरमत् इति प्रश्नस्य उत्तरं यच्छति। पुनः प्रश्न आगच्छति हे कति विष्टा नाम यन्ति अन्नानि विष्टा इत्युक्ते अन्नं कति अक्षराणि कति होमाः समिधा कति प्रकाराः ऋतौ कति होताराः सन्ति एतेषां प्रश्नानाम् उत्तरमपि उद्गाता किं कथयति यज्ञस्य षड् अन्नानि सर्वेषाम् अन्नानां षड् रसात्मकतात् चव्य तस्य लेह पेय इति अन्नं वर्तते परन्तु वैदिक वाङ्मये अन्नं प्रसंगे या चर्चा श्रूयते तत्र लिखितं वर्तते कति अन्नानि इत्युक्ते षट् अन्नानि कन षड् रसात्मकत्वात् अस्मिन् जगति षड् रसात्मकं तत्त्वं विद्यते अतः अन्नानि इत्युक्ते षड् अन्नानि कियत् अन्नानि नाम षड् अन्नानि अस्य यज्ञस्य कति अक्षराणि जनाः कथयन्ति कति अक्षराणि त्रिषष्टि चतुष्षष्टि वा वर्णाः सम्भूमते स्मृताः इति श्रूयते परन्तु वैदिक भाषायां वैदिक संहितायां तत्र अक्षराणि संख्या श्रूयते शतम् अक्षराणि छन्दोभिः यज्ञ निष्पद्यन्ते तानि च छन्दांसि कथम् इत्युक्ते गायत्री श्निक अनुष्टुप् बृहति पंक्ति त्रिष्टुप् जगति सक्वयति सकति अष्टि अत्यष्टि द्वितीय अत्यष्टि अतिदृष्टि कृति अकृति प्रकृति विकृति शक्ति भेदेन तत्र छन्दसां चर्चा श्रूयते तत्र अक्षराणि संख्या कथम् इत्युक्ते तत्र गायत्री छन्दसि 24 अक्षराणि विद्यते 24 वर्णाः अतिद्रुति 67 अक्षराः आहत्य वा एवं द्वे मिलित्वा 100 अक्षराणि भवन्ति। पुनः अनेन प्रकारेण उष्णिक् छन्दसि 28 अक्षराणि सन्ति तथा ध्रुति छन्दसि 270 एवं आहत्य 7 अनुष्टुप् छन्दसि 230 अत्यष्टि 68 एवं आहत्य 100 अष्टि छन्दसि 64 बृहति 37 आहत्य 100 अनेन प्रकारेण अतिसक्वरि षष्टि पंक्ति छन्दसि 40 आहत्य 100 अनेन प्रकारेण जगति 65 चतुस्सप्तति एव 100 इति आहत्य अनेन प्रकारेण 100 अक्षराणि भवन्ति। पुनः कति
कति एव अस्य कति होमाः इत्युक्ते 80 होमाः। 80 होमाः कथं न अश्वमेध कर्मणि इतः पूर्वं मया उक्तम्। अत्र अश्वमेध पर्वणि कति 184 पुरुष पशूनां तु आलम्बनं भवति पुरुषमेध जागे, परन्तु अश्वमेध जागे आहत्य 400 इतः पूर्वं मया उक्तं 400 संख्यकानां तत्र ज्ञां के सन्ति केचन सन्ति केचन भवन्ति वा। अस्तु श्रूयते। मध्ये मध्ये कदाचित् दूरवाणी आगच्छति चेत् तदर्थं इदानीं समापयामः वा? अस्तु समापयामः। मध्ये अत्रैव अस्तु अद्य अत्रैव अस्तु पुनश्च परस्मिन् पर्याये पर्यालोचने अश्वमेध प्रकरणं तु बहु दीर्घ प्रकरणं भवति। अस्तु संक्षेपेण कथयामि, सारांशः एव कथयामि। तत्र अधिकं वर्तते यदि इदानीं चर्चयामश्चेत् बहुकालः भविष्यति, अतः संक्षेपेण कथयामि यत् अश्वमेधयागः भवति एव मुख्यरूपेण अयं यागः भवति एव वैदिकयागः। वैदिकयागः नाम श्रौतयागः। श्रौतयागानां प्रकल्पनाम् एव मुख्यरूपेण सृष्टि विज्ञापयितुमेव विद्यते। इयं सृष्टिजा सृष्टि दृश्यते। अस्याः सृष्ट्याः सम्यक् परिपालनाय सम्यक् सञ्चालनाय वैदिकयागानाम् आवश्यकता दृश्यते। तत्रापि अश्वमेधयागस्य महत्वपूर्ण भूमिकां दृश्यते। अतः अधिकं किमपि वक्तव्यं नास्ति, यतोहि कालोऽपि अधिकं सञ्जातः। इदानीं सर्वेषां जे अत्र उपस्थिताः सन्ति सर्वे मम गुरुचरणाः, आचार्याः, अध्यापकाः, प्राध्यापकाः, छात्राः, छात्राश्च सर्वेषां कृतेव प्रणमाञ्जलिं विनिवेदयामि। सर्वेषां कृतेव मम नमस्कारः। अत्र मम गुरुचरणाः सन्ति प्रोफेसर सत्पथि महाभागाः, एवं च आचार्याः प्रमोद चंद्र मिश्र महोदयाः, एवं च अन्ये सर्वे आचार्याः गुरुचरणाः। सर्वेषां प्रणमाञ्जलिं विनिवेद्य विरमामि विस्तरात्। सर्वेभ्यो नमो नमः। सर और कौन कहिबी अधिका ना बंद करिया ना कौन कि शुभुनी मु आपन हाँ एठी थाउ आमे पुणी पर आ गोटे पर्याय ताउ आलोचना करिया घंटे तो ठीक है। मो आवाज आसुला तो समते सुना जाउतला तो। हाँ हाँ सुबुजी वर्तमान से प्रशांत सा टिके ये करि दियो तो सता पर कथा प्रशांत आज्ञा। बहु शोभनम व्याख्यानम आचार्याणां शत्रुघ्न पाणिग्राही महोदयानां भवद्विदानीमेव अश्वमेध याग प्रकरणं तु अस्माकं यजुर्वेदे विशालं प्रकरणं भवति। प्रायशः तत्र 12 अध्यायाः एव संलग्नाः सन्ति। यतो हि मे विद्वांसः सन्ति, एतदर्थं प्रत्येकं बिन्दुम् आश्रित्य एव व्याख्यान उपस्थापितवन्तः। अश्वमेध याग इत्यत्र सूर्येण सह अस्याः प्रकृतेः एव मिलनं सम्पर्कः तत्रैव वैज्ञानिकता वर्तते। यथा पश्यन्तु पुनः पुनः एव तेषां व्याख्याने ते वदन्ति अश्वमेध इति अश्वपदेन न तावत् सामान्य पशु अस्माभिः यः पशुः दृश्यते अश्वत्थेन स पशुः न भवति।
तत्र तु भगवान् सूर्यः एव अश्वत्वेन तत्र गृहीतः, यतो हि भगवान् सूर्यबाजिरूपेण अश्वरूपेण एव शुक्लयजुर्वेदम् उपस्थापितवन्तः याज्ञवल्क्य महर्षिभ्यः। अस्तु तर्हि अद्य तेषां व्याख्याने भवद्भिः बहु विषयाणां नवीनतत्त्वानामेव ज्ञानं प्राप्तवन्तः भवन्तः सर्वे। अत्यन्तं शोभनं व्याख्यानम्। अश्वमेधयाग प्रसंगे अन्येपि यागाः समागच्छन्ति। तत्र तु श्रीप्राप्ति निमित्तं पापनिवृत्ति निमित्तम् एव पुराणे महाभारते अपि अश्वयाग प्रसंगः व्यासेन उपस्थापितः। यथा अस्माकम् आचार्य हरिकृष्ण सत्पथि महोदय इतः पूर्वम् उक्तवन्तः यतो इदानीं वैज्ञानिकानां नाम ग्रहण काले तु आइन्स्टाइन गैलीलियो प्रमुखानां नाम ग्रहणं भवति, किन्तु वस्तुतः अत्रैव भगवान् व्यासः अचतुर्वदनो ब्रह्मा, चतुर्वदनं नास्ति किन्तु ब्रह्मा इत्येव भगवता व्यासेन यत् लिखितं तस्य गवेषणम् अपेक्षते। भारतीय ज्ञान परम्परायामेव महत्वपूर्णं स्थानम् अस्ति। आदिकवि वाल्मीकिः चिन्तयन्तु कथं तावत् आदिकवि वाल्मीकिः रामायणं लिखितवान्। रामायणस्य प्रत्येकचरिते मनोवैज्ञानिक तत्त्वं वर्तते। तेषां व्याख्यानं वयं करिष्यामः। अत्र ते उपस्थिताः सन्ति आचार्यः अस्माकं गुरुपादाः हरिकृष्ण सत्पथि महोदयाः, तेषाम् आशीर्वादेन कार्यक्रमोऽयं प्रचलति। तत् अतिरिच्य अत्र प्रायशः भारतस्य सर्वेषु राज्येषु आचार्याः आगतवन्तः। पश्यन्तु अतनु आढ्य महोदयः, अतनु बंदोपाध्याय महोदय, बलभद्र करण महोदय, विश्वनाथ महता, चंदन महंती, धनंजय वासुदेव द्विवेदी रांचीतः, हरिश्चंद्र पुत्तावर्य बलांगीरतः, ओंकारनाथ पाठक अस्माकं मित्रमणय वरिष्ठाः वैदिकाः बंगालतः एव, प्रभांशुपाल, सावित्री सत्पथि मातृकल्पा सदा सद्वा अस्मान् प्रोत्साहयितुं समागच्छन्ति। आशीष मोहम्मद, शोभा मंडल, उमाकांत पंडावर्यः, अन्येपि चक्रधर बेहरा महोदयः, अस्माकं पण्डिचेरितः, केरलतः नारायण नमोदरी महोदयः, इमे सर्वे अत्र उपस्थिताः सन्तः अस्मान् प्रोत्साहितवन्तः। सर्वेभ्यः एकतन्त्रेण एवं धन्यवादं व्याहरामि। इदानीं शान्तिपाठस्य कालः समागतः। अहम् अनुरुन्धे आचार्यः उमाकान्त पण्डा महोदय अस्माकं व्यासश्री महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य निर्देशकाः सन्ति। गुरुकुल संस्कृत महाविद्यालयस्यापि अध्यक्षराः सन्ति। अहम् अनुरुन्धे शान्तिमन्त्रम् उपस्थापयन्तु आचार्य। हरि ओम प्रजापतये नमः। ओम परमात्मने नमः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम देहो शांति, अंतरिक्षं शांति, पृथिवी शांति, रापः शांति, ओषधय शांति, वनस्पतय शांति, विश्वे देवा शांति, ब्रह्म शांति, सर्वं शांति, शांतिरेव शांति, सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। सर्वे अनम्यूट कुर्वन्तु। विश्व कल्याणार्थं प्रार्थनां करिष्यामः। सर्वे ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। शान्तिः भारतम् जयतु जयतु अनुसन्धानम्, जयतु व्यासायनम्।